परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओं नमः पाणिनिकात्यायन पतंजलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो वंश ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। प्रातिपदिकार्थसूत्रस्य अन्यैः काशिकाकारादिभिः यद्व्याख्यानं कृतं तत् खण्डयति मनोरमाकारः। तादृशं व्याख्यानं सम्यक् नास्ति इति। किं तत् व्याख्यानमिति ह्यः आरब्धं। एकवारम् अनुवादं कृत्वा समाधानं पश्यामः। सामान्यतः पश्यन्तु, ह्यः एव इदं जातम्। अयं भागः स्वल्पः भागः, परन्तु समाधानकथनार्थं पूर्वपक्षत्वेन उपात्तः सः भागोऽपि किञ्चित् स्मर्तव्यः। यत्तु प्राचोक्तं प्रातिपदिकार्थः सत्ता इति। तैरुक्तं प्रायुकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे प्रातिपदिकार्थः इत्युक्तौ सत्ता। यच्च व्याख्यातं यो अर्थः सन्नित्येव केवलं भासते, न जात्यादिरूपः न लिंगसंख्याकारकयोगी सः विवक्षितः। यः अर्थः सन् उच्चैः सन् नीचैः सन् कृष्णः सन् एवं रीत्या तेषाम् अभिप्रायः। समीचीनम्। अतः यः अर्थः सन् इत्येव केवलं भासते सः प्राविकार्थः इति। नाम न जात्यादिरूपः एवं जात्यादिरूपः नास्ति इत्युक्तौ जात्यादिना न रूप्यते इत्यर्थः। नाम जात्यादिधर्मविशिष्टः नास्ति इत्यर्थः। एवं सः न लिङ्गसंख्याकारकयोगी, लिङ्गेन संख्यया च अन्वयं नार्हति सः शब्दः। लिङ्गसंख्याभ्याम् अन्वयं नार्हति, योगं नार्हति। न लिङ्गसंख्याकारकयोगी सः विवक्षितः। यथा अव्ययार्थः। अव्ययार्थः एवमस्ति। समन्वयः क्रियते। यथा अव्ययार्थो हि केवलम् अस्तीति शक्यते वक्तुं, न पुनः ईदृशः तादृशः इति। इदानीं मनोरमायां किमस्ति, न जात्यादिरूपः न लिङ्गसंख्याकारकयोगी सः विवक्षितः। यथा अव्ययार्थः इत्युक्तम्। अनन्तरं यथा अव्ययार्थो हि पुनः यथा इति किमर्थमिति समीचीनं। वाक्ये अन्वयः किञ्चित्
किं भिन्नतया भाति समीचीनं ज्ञातं यथा शब्दः द्विवारं प्रयुक्तः भवद्भिरपि एवं भाव्यते वा न वा किमुक्तम् अव्ययार्थो हि इत्युक्ते यथा अव्ययार्थः इत्युक्तम् अव्ययार्थो हि समीचीनं जातं यथा अव्ययार्थः इत्युक्तम् अव्ययार्थः तादृशः न जात्यादिरूपः न लिङ्गसङ्ख्याकारकयोगी इदानीं किं वक्तव्यं यथा यथा किमर्थम् अव्ययार्थो हि इति किल किल मया किं भाव्यते पश्यन्तु यथा अव्ययार्थः यथाव्ययार्थो हि समीचीनं यथा इति अव्ययं स्वीकृत्य समीचीनं यथाव्ययार्थो हि अन्यथा यथा पदं कुत्र अन्वेति समीचीनं ज्ञातं वा यथा अव्ययार्थः इत्युक्तम् अव्ययार्थो हि इति किल प्रक्रान्तव्यं यथाव्ययार्थो हि यथा इति अव्ययमेव स्वीक्रियतां यथाव्ययार्थो हि यथा इत्यपि अव्ययं किल अव्ययार्थो हि केवलम् अस्ति इति शक्यते नाम सन् इति वक्तुं शक्यते इति किञ्चित् एवं रूपेणापि वक्तुं शक्यते इति सूचितं तावन्मात्रं समीचीनं केवलम् अस्य अव्ययार्थः सर्वत्र अव्ययार्थः केवलम् अस्ति इति वक्तुं शक्यते सन् इति प्रतीत्यर्हः सः अव्ययार्थः न पुनः ईदृशः तादृशः इत्युक्तौ यदा लिङ्गान्वयः सम्भवति कारकान्वयः सम्भवति तदानीं कीदृशः इति प्रश्नः आगच्छति ईदृशः तादृशः इति वक्तुं सम्भवति परन्तु अत्र अव्ययार्थे लिङ्गस्य अन्वयः नास्ति समीचीनं संख्यायाः अन्वयः नास्ति कारकस्य अन्वयः नास्ति इति कृत्वा नाम क्रियायाम् अन्वयः नास्ति इत्यर्थः इति चेन्न इति एतेषां पूर्वपक्षः एवञ्च अत्र प्रातिपदिकार्थविवरणे एव एतेषां प्रयासः अन्यत्र विवरणे मात्रपदमस्ति लिङ्गाधिक्ये परिमाणाधिक्ये इत्येव सूत्रं चलति सूत्रार्थः सम्भवति अत्र प्रातिपदिकार्थः कीदृशः इति अर्थवर्णने एव वैशिष्ट्यमस्ति समीचीनम् अतः एभिः एवं व्याख्यातं समीचीनम् इदं प्रधानम् अनन्तरं परिमाणपदस्य कुत्र तात्पर्यमिति यदि आवश्यकता अस्ति चेत् तदपि निरूप्यते नो चेत् त्यज्यते प्रायिकार्थः इत्यत्र तु इदं वैशिष्ट्यम् इति चेन्न उच्चैः नीचैः इत्यादि शब्दानां सन्नित्याकारक प्रतीतिजनकत्वस्य सर्वतन्त्र विरुद्धत्वात् इदानीं घटस्सन् पटस्सन् इत्यादि प्रतीतिः अस्ति उच्चैः सन् इति प्रतीतिः अस्ति वा यद्द्रव्यम् अनुभूयते तस्यैव नाम तस्यैव किं सन्नित्याकारक प्रत्यययोग्यत्वं प्रतीतियोग्यत्वं प्रतीत्यर्हत्वं नाम तेन पदेन सामानाधिकरण्येन अन्वयः घटते इति समीचीनं यथा घटस्सन् पटस्सन् इति वक्तुं शक्यते एवम् उच्चैः सन् नीचैः सन् इति कुत्रापि नास्ति अतः सर्वतन्त्रविरुद्धम् इदं समीचीनं तदेव उक्तम् उच्चैः नीचैः इत्यादि शब्दानां सन्नित्याकारक प्रतीतिजनकत्वस्य सर्वतन्त्रविरुद्धत्वात् अस्त्यादि सामानाधिकरण्यस्यापि असत्वार्थकेषु दुर्लभत्वात् कुतः एतानि अव्ययानि असत्वार्थकानि इतः प्राक् मया उक्तं किल सत्वं नाम द्रव्यं द्रव्यार्थकं चेत् तर्हि सन् इति प्रतीतिमर्हति परन्तु एतानि पदानि असत्वार्थकानि अद्रव्यार्थकानि अतः अद्रव्यार्थकेषु एतेषु अव्ययेषु
सन्निति पदसामानाधिकरण्यम् अथवा अस्यादि पदसामानाधिकरण्यं वक्तुं नैव शक्यते। समीचीनं। सन् इत्यस्य अस्ति इत्यस्य एकैव अर्थः पर्यायपदत्वेन स्वीकृतम्। अस्यादि सामानाधिकरण्यस्यापि असत्वार्थकेषु दुर्लभत्वात्। अपि च किमुक्तं न लिङ्गसङ्ख्यककारकयोगी इति त्वदुक्तिविरोधाच्च। कथं भवति? यदि सन्नित्याकारक प्रतीत्यर्हत्वम् अस्ति चेत् अथवा सन् अस्ति इत्यादि पदसामानाधिकरण्यम् अस्ति चेत् तर्हि कारकत्वम् अस्ति तस्य। घटः सन् पटः सन् घटः अस्ति पटः अस्ति इत्यादौ सन्नित्याकारकप्रतीतिविषये तस्मिन् कारकत्वम् अस्ति। यदा कारकत्वम् अस्ति न लिङ्गसङ्ख्याकारकयोगी इति कथं वक्तुं शक्यते? इति परस्परविरुद्धम् अस्ति। समीचीनं। सन्नित्याकारकप्रतीतिविषयत्वमस्ति परन्तु लिङ्गसङ्ख्याकारकयोगः नास्ति इति परस्परविरुद्धम् एतत्। न लिङ्गसङ्ख्याकारकयोगी इति त्वदुक्तिविरोधाच्च। पदान्तरोपस्थापितस्य तथा नास्ति। पदान्तरोपस्थापितं च इति पदेन उपस्थापितं समुच्चयः अर्थः तस्य अस्यादि सामानाधिकरण्यम् अस्ति। एवम् उच्चैः इत्यस्य ऊर्ध्वदेशे उच्चैः अस्ति, नाम ऊर्ध्वदेशे काचन पताका अस्ति, ऊर्ध्वदेशे पताका अस्ति। एवं नीचैः नाम अधोदेशे इति एवं रीत्या उच्यते। तस्य पदान्तरोपस्थापितं यदस्ति पदान्तरेण उपस्थापितं नाम एतदर्थबोधकम् अन्यत् पदं स्वीक्रियते तस्य अस्ति सामानाधिकरण्यं किल। समुच्चयः इत्यस्य अस्ति सामानाधिकरण्यम् अस्ति चेत् समुच्चयवाचक चशब्दस्यापि अस्ति सामानाधिकरण्यम् अस्ति इति एतेषाम् आशयः भवति। तदेव उच्यते, तदेव खण्ड्यते। एवं तस्य आशयः एवमस्ति भोः। तत्र साक्षात् चपदस्य अस्ति सामानाधिकरण्यं न भवेन्नाम साक्षात् चपदस्य चशब्दार्थक पदान्तरं स्वीक्रियते। चशब्दार्थः समुच्चयः, तदर्थकं पदान्तरं समुच्चयादि पदान्तरं स्वीक्रियते। तस्य अस्यादि सामानाधिकरण्यम् अस्ति किल इति तस्य आशयः। तूष्णीं प्रश्नः भोः अयम्। अव्ययविषये इदानीं विचारः क्रियते, अव्ययभिन्नविषये त्वया उच्यते, कथं घटते? तूष्णीं प्रश्नः, तत्र बलं नास्ति, दुर्बलः अयं प्रश्नः। अस्माकं गुरुभिः पाठनकाले कदाचित् उच्यते, एवं दुर्बलशङ्का स्यात्, गुरुभिः उच्यते स्म, नेत्रे निमील्य शङ्का भोः इयम् एवम् इदं पदं प्रयुज्यते स्म, नेत्रे निमील्य शङ्का भोः इति। पूर्वपक्षेपि दार्ढ्यम् आवश्यकम्। समीचीनं। परन्तु केवलं व्युत्पादनार्थं बहवः शङ्काः क्रियन्ते, केवलं व्युत्पादनार्थमेव। समीचीनं। तावता एवं विचारः किमर्थः इति नैव प्रष्टव्यम्। न लिङ्गसङ्ख्याकारकयोगी इति त्वदुक्तिविरोधाच्च पदान्तरोपस्थापितस्य अस्ति सामानाधिकरण्यमस्ति चेत् न तस्य अव्यावर्तकत्वात्। तेन अस्माकं किम् आगतं? तेन अस्माकं को लाभः? पदान्तरोपस्थापितस्य नाम पदान्तरस्य इत्यर्थः। पदान्तरस्य तत्समानार्थकस्य पदान्तरस्य अस्यादि सामानाधिकरण्यमस्ति इति चेत् तेन अस्माकं किम् आगतम्? अव्यावर्तकत्वात्। अपि च न पुनरित्यादि वाक्यशेषविरोधाच्च। इदानीं न पुनः ईदृशः तादृशः इति तत्र समर्थनवेलायाम् उक्तं किल। न पुनः केवलम् अस्ति इति वक्तुं शक्यते, न पुनः ईदृशः तादृशः इति। यदि पदान्तरं प्रयुज्यते चेत् ईदृशः तादृशः इत्यस्यैव।
ऊर्ध्वदेशे अधोदेशे समुच्चयः इत्यादि पदानि प्रयोज्यन्ते चेत् ईदृशत्वं तादृशत्वं वक्तुं शक्यते एव न पुनः ईदृशः तादृशः इति कथं पदान्तरं यदि प्रयुज्येत समीचीनं पदान्तरोपस्थापितस्य अस्तिसामानाधिकरण्यमस्ति चेत् न तस्य अव्यावर्तकत्वात् न पुनरित्यादि वाक्यशेषविरोधाच्च ईदृशः तादृशः इति वाक्यशेषविरोधः भवति अपि च कृष्णः श्रीः इत्यादौ अव्याप्तेश्च भवता किमुक्तं तूष्णीं सन् इति लिङ्गसङ्ख्या अन्वय अयोग्यः लिङ्गसङ्ख्याद्यन्वय अयोग्य एव सन्नित्याकारकप्रतीतिविषयः इति किल भवता उक्तम् उच्चैः नीचैः इत्यादिकं सन्नित्याकारक पदसामानाधिकरण्यमस्ति इति उक्तौ तैः एवमेव अस्याः प्रतीतेः एवमर्थः किल उक्तं लोके तु सन्नित् इत्यस्य एवमर्थः नास्ति लिङ्गसङ्ख्याद्यनन्वितस्यैव अर्थस्य सन्नित्याकारकप्रतीतिविषयत्वमिति नास्ति परन्तु किमस्ति कृष्णः श्रीः इत्यादौ अव्याप्तेश्च नाम तत्र सन्नित्याकारकप्रतीतिः नास्ति वा अस्ति किल इत्युक्तौ तेषां मतमाधारीकृत्यैव इदानीं खण्डनम् इदं समीचीनं सिद्धान्तरीतिम् आधारीकृत्य इदं खण्डनं नास्ति तेषां मतम् आधारीकृत्यैव तेषां मतं किमस्ति लिङ्गसङ्ख्याद्यनन्वितस्यैव अर्थस्य सन्नित्याकारकप्रतीतिविषयत्वमिति तेषाम् अभिप्रायः किल एवञ्च कृष्णः श्रीः ज्ञानम् इत्यादौ तादृश प्रतीतिः लिङ्गसङ्ख्याद्यनन्वित अर्धक सन्नित्याकारकप्रतीतिः नैव वक्तुं शक्यते एवञ्च प्रायुगार्थः नास्ति प्रायुगार्थे प्रथमा नैव सिद्ध्यति कृष्णः श्रीः ज्ञानम् इत्यादौ न च लिङ्गग्रहणात् तत्सिद्धिः मास्तु लिङ्गे प्रथमा लिङ्गं भासते किल तत्र अव्ययानां लिङ्गं न भासते तत्र तेन तदंशेन अस्तु अत्र एतदंशेन अस्तु लिङ्गे प्रथमा इति लिङ्गमात्रे प्रथमा इति अंशेन अस्तु लिङ्गे प्रथमा इत्युक्तौ मात्रपदमस्ति लिङ्गमात्रे प्रथमा इति लिङ्गमात्रं भासते वा प्रवृत्तिनिमित्तं तदाश्रयोऽपि भासते कृष्णत्वं कृष्णत्वाश्रयः कृष्णोऽपि भासते प्रातिपदिकार्थोऽपि वस्तुतः यः किं वक्तव्यः प्रातिपदिकार्थः अस्ति सः भासते कृष्णशब्दात् केवलं लिङ्गमात्रं भासते वा तदेव उच्यते न च लिङ्गग्रहणात् तत्सिद्धिः मात्रशब्देन अधिकव्यवच्छेदात् मात्रशब्देन अधिकव्यवच्छेदः अस्ति केवलं लिङ्गमात्रस्य यदा प्रतीतिः तदानीमेव किल तटस्तटी तटम् इत्यादौ उदाहरणं ग्रन्थकारेण दत्तम् इदानीं कृष्णः श्रीः ज्ञानम् इत्यादिकमपि वक्तव्यं परन्तु रीतिः भिन्ना जाता इदानीं प्रायुगार्थः अन्यः जातः अतः लिङ्गाधिक्ये प्रथमा इति नैव वक्तुं शक्यते वस्तुतः लिङ्गाधिक्ये प्रथमा इत्यस्य उदाहरणमेव नैव लभ्यते इति भाति एतेषां मते एं भोः लिङ्गाधिक्ये किम् उदाहरणं लभ्यते किम् किम् एतयोः भानम् अनूर्तमेव भवति किल एतेषां पक्षे किम् उदाहरणं भवितुमर्हति इति उदाहरणमेव नैव अस्ति इति भाति एवं परिमाणमात्रे इत्यत्रापि एवमेव किं क्लेशः परिमाणमात्रस्य भानमस्ति वा तत्र एवमेव क्लेशः नाम स्वार्थस्यापि भानमस्ति किल प्रवृत्तिनिमित्तस्यापि भानमस्ति किल समीचीनं न च लिङ्गग्रहणात् तत्सिद्धिः मात्रशब्देन अधिकव्यवच्छेदात् समीचीनं भोः भवद्भिः एकवारम् एतत् शब्दरत्नसमाप्त्यनन्तरं भवत्सु एकेन अनुवादः कर्तव्यः समीचीनम् एते छात्राः शोधछात्राः बहु सम्यक् अनुवादं कुर्वन्ति भवद्भिरपि भोः स्नातकोत्तरकक्षायां ये सन्ति ते भवद्भिरपि सम्यक् एक अनुवादः कर्तव्यः अभ्यासः यदि आगच्छति तर्हि समीचीनं भवति वक्तुं प्रभवन्ति यत्तु मतं भवतु अभ्यासं कुर्वन्तु
किञ्चित् क्लेशः अस्ति, अहमेव अङ्गीकरोमि, परन्तु अभ्यासः कर्तव्यः भवतु। इदानीं शब्दरत्नं प्रति आगच्छन्तु। जात्यादिरूपः इति यच्च व्याख्यातं योऽर्थः सन्नित्येव केवलं भासते न जात्यादिरूपः इति। जात्यादिना रूप्यते इति व्युत्पत्त्या जात्यादिधर्मविशिष्टः इत्यर्थः। समीचीनं, जात्यादिधर्मविशिष्टः इत्यर्थः। ननु उच्चैरादीनामपि आधारतात्वविशिष्ट आधारताशक्तिः वाच्या। जात्यादिः तत्रापि भासते। जात्यादियुक्तो कश्चन धर्मः आधारतात्वम्, आधारताशक्तिः, तत्र आधारताशक्तिप्रधानः अयं शब्दः। एवञ्च आधारतात्वरूपेण इयम् आधारता भासते, अतः जात्यादिरूपः अस्ति। समीचीनं, तदेव उच्यते। ननु उच्चैरादीनामपि आधारतात्वविशिष्ट आधारताशक्तिः वाच्या इति तदप्रसिद्धिः। तदप्रसिद्धिः इत्युक्तौ न जात्यादिरूपः इति अप्रसिद्धिः, जात्यादिरूपत्वाभावस्य अप्रसिद्धिः। समीचीनं, जात्यादिरूपत्वमेव अस्ति एतेषामपि इत्यतः तद्व्याचष्टे। अतः न जात्यादिरूपः इति त्यक्त्वा न लिङ्गसङ्ख्याकारकयोगी इति अर्धान्तरे गतं। न लिङ्गसङ्ख्याकारकयोगी। कथञ्चित् जात्यादि धर्मविशिष्टत्वं कथञ्चित् वक्तुं शक्येत, परन्तु लिङ्गसङ्ख्याकारकयोगस्तु कथमपि नैव वक्तुं शक्यते। समीचीनं। न लिङ्गेति ईदृशः तादृशः इति। न पुनः ईदृशः तादृशः इत्यस्य को अर्थः? अमुकलिङ्गादिः इत्यर्थः। स्पष्टता तत्र शब्दरत्नकारैः अत्यन्तं स्पष्टता आनीयते। ईदृशः तादृशः अमुकलिङ्गः इत्यर्थः। अयं पुंलिङ्गः, अयं स्त्रीलिङ्गः, अयं नपुंसकलिङ्गः इति नैव वक्तुं शक्यते इत्यर्थः। ईदृशः तादृशः इति नैव वक्तुं शक्यते। कृष्णादिशब्देषु घटादिशब्देषु अयं शब्दः पुंलिङ्गः, अयं शब्दः स्त्रीलिङ्गः, अयं शब्दः नपुंसकलिङ्गः इति वक्तुं शक्यते। अत्र तथा वक्तुं नैव शक्यते। समीचीनम्। इति चेन्न। इति ग्रन्थे किमस्ति? उच्चैः नीचैः इत्यादि शब्दानां सन्नित्याकारकप्रतीतिजनकत्वस्य सर्वतन्त्रविरुद्धत्वात्। घटस्सन् पटस्सन् इतिवत् उच्चैः सन् नीचैः सन् इति प्रतीतिः सर्वतन्त्रविरुद्धा। अतः ईदृशप्रतीतिरेव नास्ति। इदानीं शब्दरत्ने ननु सन्नित्याकारकप्रतीत्यभावेपि, सन्नित्याकारकप्रतीतिः मास्तु, प्रतीत्यभावेपि अस्ति सामानाधिकरण्यं स्यात्। अस्ति सामानाधिकरण्यम् अस्ति किल, उच्चैः अस्ति नीचैः अस्ति इति अस्ति किल इत्युक्तौ अस्त्यादि सामानाधिकरण्यस्यापि असत्वार्थकेषु दुर्लभत्वात् इति मनोरमाकारेण उक्तम्। अद्रव्यार्थकेषु अस्ति सामानाधिकरण्यमपि नैव वक्तुं शक्यते। द्रव्यार्थकेष्वेव अस्ति सामानाधिकरण्यं, न तु अद्रव्यार्थकेषु। जातिः इत्युक्तौ वा? जातिः इत्युक्तौ प्रवृत्तिनिमित्तं, प्रवृत्तिनिमित्तम्। अत्र इदमेव विवक्षितम्। अत्रैव उक्तं भोः, यन् धर्मं प्रवृत्तिनिमित्तीकृत्य व्यवहारः जायते सः धर्म एव प्रवृत्तिनिमित्तम् इति ग्रन्थे एव कुत्रचित् उक्तं, मूले एव। एकनिमिषं, मैक् मध्ये वदन्तु।
तत्र शेखरव्याख्याने वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारताश्रयत्वं प्रवृत्तिनिमित्तत्वं समन्वयः क्रियतां कुत्रचित् यथा नाम घटः इति घटत्वं तत्र समीचीनं शृण्वन्तु घटत्वं वाच्यं एकं घटः इति शब्दः अस्ति घटत्वं प्रवृत्तिनिमित्तं जातिः तत्र समन्वयः क्रियते वाच्यत्वं घटः घटत्वं वाच्यत्वमपि अस्ति वाच्यवृत्तित्वमपि अस्ति अतः अनन्तरं वाच्यवृत्तित्वे प्रकारतया भासमानमपि एकनिमिषं वाच्यवृत्तित्वम् इत्युक्तौ वाच्यः घटः तद्वृत्तित्वम् अस्ति वाच्यत्वं घटः यतः केवलं जातावेव शक्तिः इति वादिनः मीमांसकाः सन्ति जातिशक्तिवादिनः समीचीनं व्यक्तिस्तु आक्षिप्यते इति परन्तु अन्यैः दार्शनिकैः उभयत्र आक्षेपः किमर्थं जातौ व्यक्तौ च शक्तिः इत्युक्तम् एवञ्च वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारताश्रयत्वं वाच्योपस्थिति प्रकारताश्रयत्वं समन्वयः क्रियताम् अत्र घटत्वं वाच्योपस्थिति प्रकारतया एव भासते प्रतीतिः कीदृशी घटत्वविशिष्टे घटे समीचीनं भोः प्रतीति वाच्योपस्थितिविषयत्वम् इत्युक्तौ उपस्थितिर्नाम ज्ञानं तद्विषयत्वम् इति वक्तव्यं किल तत्र किं ज्ञानप्रतीतेः आकारः कः घटत्ववान् घटः समीचीनम् अयं वाच्योपस्थितिः नाम वाच्यशब्देन या उपस्थितिः जायते तस्याम् उपस्थितौ अयं धर्मः प्रकारतया भासते समीचीनमस्ति अतः समीचीनम् उक्तं भोः अतः वाच्यं घटत्वादिकं जातिः इत्युक्तौ प्रवृत्तिनिमित्तम् इत्यर्थः सर्वत्र जातिः इति मास्तु सर्वत्र जातिः इति मास्तु इदानीम् आकाशः इत्यस्ति भोः आकाशशब्दात् प्रथमा कथं भवति प्रथमा जातिः इत्युक्तौ आकाशत्वं जातिर्वा व्यक्तेरभेदः इति जातिबाधकः अस्ति किल जातिबाधकसङ्ग्रहे षण्णां जातिबाधकानां मध्ये तत्र व्यक्त्यैक्यम् इति जातिबाधकमस्ति किल स्वाश्रय व्यक्तेन व्यक्त्या किं भवतु मया किमुच्यते तत्र प्रवृत्तिनिमित्तम् इत्युक्तौ धर्मः आकाशत्वं धर्मः इत्युक्तौ स्वरूपसम्बन्धेनैव वर्तते इदानीम् आकाशत्वं धर्मः आकाशे केन सम्बन्धेन वर्तते समवायसम्बन्धेन वर्तते वा जातिव्यक्त्योः किल समवायसम्बन्धः अयं धर्मः केन सम्बन्धेन वर्तते स्वरूपसम्बन्धेन वर्तते नाम व्यक्त्यैक्यमेव आकाशत्वं नाम आकाशस्वरूपमेव इत्यर्थः समीचीनम् एवञ्च इदानीं समीचीनं सम्यक् पृष्टं नाम प्रवृत्तिनिमित्तम् इत्यर्थः शब्दरत्ने ननु सन्नित्याकारकप्रतीत्यभावेपि अस्तिसामानाधिकरण्यं स्यात् इति शब्दरत्ने अवतारिका समाधानम् एवम् उक्तम् अस्त्यादिसामानाधिकरण्यस्यापि असत्वार्थकेषु दुर्लभत्वात् अद्रव्यार्थकेषु इयं प्रतीतिः अस्तिप्रतीतिः अस्यादिप्रतीतिरपि दुर्लभा सन्नित्याकारकप्रतीतिः नास्ति चेत् अस्ति इत्याकारप्रतीतिः कथं भवति भोः शब्दभेदः अर्थस्तु एक एव किल किं पर्यायशब्दः दुर्लभत्वात् अपि च न लिङ्गसङ्ख्याकारकयोगी इति त्वदुक्तिविरोधाच्च अपि च त्वदुक्तिविरोधः इदानीम् अस्तिसामानाधिकरण्यम् अस्ति चेत् कारकयोगः अस्त्येव कारकत्वम् अस्त्येव लिङ्गसङ्ख्याकारकयोगी न इति कथं वक्तुं शक्यते तद् विरोधाच्च तदेव उक्तं न लिङ्गसङ्ख्याकारकयोगी इति त्वदुक्तिविरोधाच्च विरोधाच्चेति सन्नित्यनेन सामानाधिकरण्ये कारकत्वस्य दुर्वारत्वादिति भावः समीचीनं सन्नित्यनेन अथवा अस्ति इत्यनेन सामानाधिकरण्यम् अस्ति चेत् किं भवति कारकत्वं दुर्वारं समीचीनम् एवञ्च एकदा
अस्तिसामानाधिकरण्यमस्ति अनन्तरं लिङ्गकारकयोगः लिङ्गसङ्ख्याकारकयोगः नास्ति इति इदं वचः परस्परं विरुद्धं परस्परविरुद्धम् इदं वचः भवतां मते विरोधाच्च शब्दरत्ने विरोधाच्च इति सन्नित्यनेन सामानाधिकरण्ये कारकत्वस्य दुर्वारत्वादिति भावः समीचीनं कारकत्वं दुर्वारम् अनन्तरं किम् उक्तं न पुनः न पुनरित्यादि वाक्यशेषविरोधाच्च इत्युक्तं न पुनरित्यादि वाक्यशेषविरोधः भवति इत्युक्तं वाक्यशेषविरोधाच्चेति तत्सत्त्वे लिङ्गादेरपि सम्भवेन तद्विरोधः इति भावः अमुकलिङ्गः इति प्रतीतिः तदानीं भवति अस्ति सामानाधिकरण्यमस्ति चेत् तथा नास्ति भोः पदान्तरोपस्थापितस्य इति तत्र ग्रन्थः अयं पदान्तरोपस्थापितस्य अस्ति सामानाधिकरण्यम् अस्ति चेत् तत्र पदान्तरोपस्थापितस्य समुच्चयादिपदस्य उच्चैः इत्यस्य ऊर्ध्वदेशे इति पदान्तरोपस्थापितस्य पदान्तरस्य अस्त्यादिसामानाधिकरण्यम् अस्ति चेत् तदानीम् अमुकलिङ्गः इति वक्तुं शक्यते समुच्चयः अस्ति अयं पुंलिङ्गः इति वक्तुं शक्यते समीचीनम् एवञ्च ऊर्ध्वदेशे अस्ति अयम् ऊर्ध्वदेशशब्दः पुंलिङ्गः इति वक्तुं शक्यते एवञ्च अमुकलिङ्गः इति वक्तुं शक्यते एव न पुनः ईदृशः तादृशः इति व्यवहारः इति कथं वक्तुं शक्यते वाक्यशेषविरोधाच्च इति शब्दरत्ने तत्सत्त्वे लिङ्गादेरपि सम्भवेन तद्विरोधः इति भावः समीचीनम् कृष्णः श्रीः इत्यादौ अव्याप्तेश्च अनन्तरं कृष्णः श्रीः इत्यादावपि अव्याप्तिः तत्र इदानीं प्रादिकार्थे प्रथमा नैव सिद्ध्यति भोः इदानीं सम्पूर्य एतावत् सूत्रमस्ति प्रायुगार्धलिङ्गपरिमाणवचनमात्रे प्रथमा कृष्णः इति रूपमेव न सिद्ध्यति बहुप्रयोगाः अस्ति कृष्णः श्रीः इति ज्ञानमिति तादृशप्रयोगाः एव न सिद्ध्यन्ति अव्याप्तेश्च इति मूले कृष्णः श्रीः इत्यादौ अव्याप्तेश्च इत्युक्तं किल तत्र अव्याप्तेश्च इति ततः सन्नित्याकारकप्रतीतेरभावादिति भावः ततः कृष्णादिशब्देभ्यः सन्नित्याकारकप्रतीतेः अभावात् अत्रैव सम्यक् द्रष्टव्यम् अत्रैव एकं वाक्यमस्ति भावप्रकाशे तत् स्वीक्रियते चेत् समीचीनं भवति कदाचित् नैव घटते अथवा संशयः तथैव अनुवर्तते कृष्णादिशब्देभ्यः सन्नित्याकारकप्रतीतिः कुतो नास्ति लोके अस्माभिः प्रयोगः क्रियते किल घटः सन् पटः सन् इति प्रतीतिः क्रियते एव एवञ्च नैव प्रतीतिः इति कथं वक्तुं शक्यते तत्र भावप्रकाशे एकं वाक्यमस्ति ततः इति पश्यन्तु कृष्णादिशब्दादि च लिङ्गसङ्ख्याद्यनन्वितस्यैव अर्थस्य तत्प्रतीतिविषयत्वस्वीकारस्य तत्सम्मतत्वात् समीचीनमस्ति लिङ्गसङ्ख्याद्यनन्वितस्यैव अर्थस्य सन्नित्याकारकप्रतीतिविषयत्वम् इति तव अभिप्रायः अत एव उच्चैः सन् नीचैः सन् इति प्रतीतिः इति त्वया अभ्युपेयते एवञ्च एतादृशप्रतीतिः कृष्णादिशब्देषु कथं भवितुमर्हति तदेव उक्तम् अव्याप्तेश्च इति ततः सन्नित्याकारकप्रतीतेरभावादिति भावः न च लिङ्गग्रहणात् तत्सिद्धिः ओह इदं त्यज्यताम् अनन्तरं लिङ्गपदमस्ति किल लिङ्गं भासते स अस्तु लिङ्गमात्रे प्रथमा इति प्रथमा सिद्ध्यति इत्युक्तौ मात्रशब्देन अधिकव्यवच्छेदात् इदानीं सूत्रं किमस्ति मात्रशब्दघटितम् इदं सूत्रं लिङ्गमात्रे प्रथमा इति वक्तव्यं लिङ्गमात्रं भासते वा
प्रवृत्तिनिमित्तं भासते एव किल। न च लिङ्गग्रहणात् तत्सिद्धिः मात्रशब्देन अधिकव्यवच्छेदादिति। शब्दरत्ने पश्यन्तु, अधिकव्यवच्छेदादिति। कृष्णत्वादेः सत्तालिङ्गाभ्याम् अधिकस्य भानात्, सत्तालिङ्गाभ्याम् अधिकं भासते, प्रवृत्तिनिमित्तम् अधिकं भासते। अतः अत्र प्रथमा नैव स्यात्। इतः प्राक् अस्माभिः किमुक्तं, तर्हि लिङ्गमात्रे प्रथमा इत्यस्य उदाहरणमेव नैव भवति इति। भवति न लभ्यते वा? यदि न लभ्यते, एकनिमेषं, यदि न लभ्यते तर्हि लिङ्गमात्रे इत्यस्य इत्येव उदाहरणमेव नैव लभ्यता इति प्रधानः दोषः किल। तन्नोक्तमत्र, तन्नोक्तमित्येत् कृष्णः श्रीः ज्ञानम् इत्यादौ अव्याप्तिः इति ज्ञायते। कथं, किम् उदाहरणं भवितुमर्हति? यत्किमपि उदाहरणं स्वीक्रियतां, स्वार्थः भासते किल। तर्हि उदाहरणमेव अप्रसिद्धं किल, तत् कुतो नोक्तं? स्त्रीत्वं कुत्र कुत्र उदाहरणं वदन्तु। भोः, स्त्रीत्वम् तेभिः किमुक्तं? स्त्रीत्वत्वं प्रवृत्तिनिमित्तं। मैक् मध्ये वदन्तु, मैक् मध्ये। अत्र स्त्रीत्वशब्दः, स्त्री इति शब्दः अस्ति, तत्र स्त्रीत्वं यद्वर्तते तत् सन् इति अस्ति। एकनिमेषं, यत् तद् लिङ्गं स्त्रीत्वम् अधिकं भासते तद् अधिकम् अस्ति। तथा नास्ति। भवद्भिः किञ्चित् योजनीयं, किञ्चित् उच्यते, परन्तु प्रतिपादने किञ्चित् आवश्यकं। स्त्री पुमान् नपुंसकम् इत्यादिकमेव उदाहरणं। समीचीनं? कथम् इत्युक्तौ, तत्र लिङ्गमेव प्रवृत्तिनिमित्तं, लिङ्गापेक्षया अधिकं किमपि नास्ति। समीचीनं? भोः, आलोचयन्तु। इदानीं लिङ्गमात्रे प्रथमा इत्यस्य उदाहरणं वक्तव्यं किल। प्रसिद्धानि यानि उदाहरणानि सन्ति, घटादिपदानि, कृष्णः इत्यादिपदानि कान्यपि भवितुं नार्हन्ति। तानि कान्यपि उदाहरणत्वेन भवितुं नार्हन्ति। तर्हि किम् उदाहरणम्? उदाहरणमेव नास्ति इति तः प्राक् अस्माभिः एकवारम् उक्तम्, असम्भवः इति। असम्भवश्चेत् प्रधानः दोषः वक्तव्यः किल। इत्युक्तौ यत्र कृष्णः इत्यादिस्थलेषु पुंस्त्वं प्रवृत्तिनिमित्तं, पुंस्त्वं लिङ्गं भासते। समीचीनं? तदेव प्रवृत्तिनिमित्तं नास्ति। समीचीनं? तदधिकतया प्रवृत्तिनिमित्तं कृष्णत्वं भासते। स्त्री पुमान् नपुंसकम् एतानि पदानि त्रीणि भवितुमर्हन्ति उदाहरणतया। तदेव मया उक्तं। तत्र स्त्री इति पदं वा स्त्रीत्वम् इति पदं वा, येभिः आरम्भे स्त्रीत्वम् इति आरब्धम्। किम्? भोः प्राविकार्थे प्रथमा नैव क्रियते किल भोः। नाम किं विवक्षितं भवता? सन्नाम तद् प्रकारीभूतधर्म एव। स्त्रीत्वे यद् स्त्री शब्देन किं बोध्यते? स्त्रीत्वविशिष्ट स्त्री। तत्र स्त्रीत्वम् एतैः प्रकार सत्तात्वेन स्वीकृतः। व्यक्तिः अधिकं भासते, अतएव इदमेव नागेशनगरे परिष्कृतं खलु।
किम नागेशेनापि शेखर इदमेव स्वीकृतं खलु सत्ता इत्येव सत्ता नाम सत्ता सामान्यतया शेखरः मास्तु भोः नाम यतः तत्र प्रतिपादनशैली अन्या अस्ति एवं अत्र अत्र अतः सत्ता इत्यनेन तद् प्रकारीभूतधर्मः इत्येव स्वीक्रियते इति भासते तथा नास्ति भोः एतैः परिष्कारः कृतः अस्माभिः किमर्थं नूतनपरिष्कारः एतैः परिष्कारः कृतः तदेव स्वीक्रियताम् इदानीं भिन्नं भिन्नं योज्यते चेत् अन्यत्र गच्छामः एतेषां काशिकाकाराणाम् एका विशिष्टा रीतिः अस्ति सत्तापदेन तेषां किं विवक्षितं केवलं सन् इति भासते इत्येतावन्मात्रं भासते तदेव उक्तम् आरम्भे पश्यन्तु प्रातिपदिकार्थः सत्ता यच्च व्याख्यातं तत्तु हरदत्तैः व्याख्यातं किं व्याख्यातं काशिकाकारेण इदम् उक्तं हरदत्तैः किं व्याख्यातं योऽर्थः सन् इत्येव केवलं भासते न जात्यादिरूपः न लिङ्गसङ्ख्याकारकयोगी सः विवक्षितः इति उक्तं किल परन्तु एतादृशं शेखरेपि नोक्तं प्राविकार्थः इत्युक्तौ एतादृशप्राविकार्थः नास्ति भोः इदं तु विशिष्टं भोः इदानीम् एतैः उच्चैः नीचैः इत्यादि साधनार्थं बहु प्रयासः कृतः परन्तु सामान्यशब्देषु किं भवति इति तु इदानीम् आलोचनीयमस्ति समीचीनं काशिकाकाराणां मतं किमिति अस्माभिरपि विवेचनीयं तूष्णीम् अत्यन्तं दुर्बलतया एवं वदन्ति वा किमिति अन्वेषणीयं परन्तु खण्डितम् अत्र तु खण्डितमेव इदानीं किं समस्तपदसङ्ग्राहकं न भवति चेत् तद्व्याख्यानं त्याज्यमेव समीचीनं भाष्यविरुद्धत्वात् तत् त्याज्यमेव ते अर्हन्ति किं ते ज्येष्ठाः मनोरमाकाराः शब्दरत्नकाराः ते अर्हन्ति अस्माभिस्तु स्वतन्त्रतया तु एवं नैव वक्तव्यम् इति भाति अतः अस्माकम् आलोचनं परिमितमस्ति समीचीनम् अतः तेषाम् आलोचनं तु बहु व्याप्तमस्ति परिमितं नास्ति समीचीनम् अतः मया किमुच्यते केचन शोधप्रबन्धाः दृश्यन्ते भोः मया तत्र इदम् असाधु इति लिखन्ति इदं साधुना इदम् असाधु एवं नैव वक्तव्यमिति लिखन्ति तत्र एतानि पदानि न प्रयोक्तव्यानि इति मम सूचना तत्र चिलुकूरु क्रोडपत्राणि इति मया उक्तं बहु विस्तृतः ग्रन्थः क्रोडपत्रं सर्वं तस्मिन् विषये यदि पश्यामः तर्हि एवमेव वक्तुं शक्यते कुतः नोक्तमिति बहु संशयः आगच्छति परन्तु एतावन्तं विचारं कृत्वा अन्ते ते वदन्ति अत्र सुधिय एव प्रमाणम् इति वदन्ति समीचीनं परन्तु किं भोः इति चिन्त्यं विचारणीयम् इति तदेव उच्यते तत् कथनार्थं ते अर्हन्ति इति परन्तु अद्यतनकाले अपि च कैयटेन मया यद् अनुभूतं तद् वदामि कैयटेन किञ्चित् कस्मिंश्चित् विषये आशङ्का क्रियते ताम् आशङ्कां स्वीकृत्य अत्र उक्त्वा अतः इदम् अत्यन्तम् अप्रमाणम् इति वदन्ति कैयटेन अनन्तरं किम् उक्तं कैयटस्य नागेशेन किं समाधानम् उक्तं तत् न पश्यन्ति इदानीं शास्त्रस्य हानिः न भवति भोः अस्माकमेव हानिः शास्त्रं सम्यक्तया पठितम् अथवा पठनार्थं यत्नः कर्तव्यः समीचीनं यतः भवत्सु बहवः परिशोधकछात्राः वर्तन्ते इति सूचयामि अस्माकम् अग्रजैः एतादृशपरुषपदानि न प्रयुक्तानि इति सुधियो विभावयन्तु इति लिखन्ति महान्ति क्रोडपत्राणि तानि तत्र एवं भवति वा इति नागेशनापि उच्यते
कुत्रचित् कैयटं चिन्त्यमिति कुत्रचित् वदति, परन्तु कैयटमहाभागानां विषये अत्यन्तम् आदरवन्तः ते नागेशाः। नागेशाः यथा तादृश आदरवन्तः कैयटानाम् उपरि, तादृशः आदरः अन्यैः ग्रन्थेषु न व्यक्तीकृतः इत्यपि ज्ञायते। तत्र नागेशमहाभागैः उद्योते तत्र एतावान् आदरः प्रदर्शितः, परन्तु कुत्रचित् चिन्त्यम् इत्येव त्याज्यम् इति, यतः ते अर्हन्ति बहु ज्ञानवन्तः। इदानीन्तनकाले अस्माकं छात्राः अपि एतानि पदानि प्रयुञ्जते, मास्तु इति। यतः शोधग्रन्थेषु मया अनुभूयते बहु क्लेशः जायते मनसि बहु क्लेशः जायते। अस्माकम् अग्रजानाम् उपरि अस्मदीयाः एवं निन्दां कुर्वन्ति इति। तन्मास्तु। इदानीं भवतां व्युत्पत्तिः महती अस्ति इति अस्माभिः ज्ञातं। भवन्तः बहु व्युत्पत्तिमन्तः इति ज्ञातं च, अस्तु, तदेव अलम् इति तेषाम् उपरि प्रहारः मास्तु इति सूचना। यतः शोधकार्यं क्रियते इति कृत्वा, यतः इदानीं सुधियो विभावयन्तु इति यदि त्यज्यते, अग्रे वादः चलति। इदानीं पुराणपत्रेषु अग्रे वादः चालनीयः। अत्रैव किं नागेशः यथा वदति चिन्त्यं त्याज्यमिति, भवन्तोपि चिन्त्यं त्याज्यमिति अत्रैव समाप्तिः क्रियते चेत् विचारान्तरस्य अवसरः प्रसङ्गः कः भवति आलोचयन्तु। अतः एतत् मनसि स्थापयन्तु। अत्यन्तं विचारः कर्तव्यः। एवं न्यासः मया कर्तुं शक्यते इति भवन्तः वदन्तु, चिन्ता नास्ति। एतदुपर्यपि पण्डितानाम् आलोचनाय त्यजन्तु, तेषाम् आलोचनाय त्यजन्तु, समीचीनं भवतु। यतः इदं मया अनुभूतम्, अतः भवतां कृते प्रत्येकं शोधछात्राणां कृते इयं सूचना मया कृता। एवञ्च इदानीं किमागतं, न च लिङ्गग्रहणात् तत्सिद्धिः मात्रशब्देन अधिकव्यवच्छेदात् इति। एवञ्च इदानीं लिङ्गग्रहणस्य इदं प्रयोजनं इदम् उदाहरणं भवितुमर्हति इति। लिङ्गाधिक्ये प्रथमा। तथा नास्ति। एतेषां मते प्रायुकार्थः सन्नित्याकारकप्रतीतिः। भोः, स्त्री सन् अथवा सती इति प्रतीतिम् अर्हति किल? एवं भोः, पुमान् सन् इति प्रतीतिः अस्ति। तदपेक्षया अधिकं किं भासते? लिङ्गं भासते। तदपेक्षया अधिकं लिङ्गं भासते, तदपेक्षया किमपि अस्ति वा? कृष्णशब्दे तु एवमस्ति, सन्निति प्रतीतिः अस्ति, तदपेक्षया सन्निति प्रतीतिरेव नास्ति। वस्तुतः एतादृशप्रतीतिं नार्हति। सन्नित्याकारकप्रतीतिः अस्ति चेत् तेनैव सिद्ध्यति किल। सन्नित्याकारकप्रतीतिः नास्ति इति किल इदानीम् आरब्धं, समीचीनम्। अतः अधिकं किमस्ति? स्त्रीत्वमस्ति इति वक्तव्यम्। अत्र कृष्णत्वमस्ति इति उक्तम्, अत्र किमस्ति? स्त्रीत्वमस्ति। कृष्णत्वं लिङ्गापेक्षया अधिकमस्ति, भिन्नमस्ति। अत्र तु स्त्रीत्वमेव प्रवृत्तिनिमित्तं किल। अतः आलोचयन्तु भवन्तः। इदानीं ग्रन्थकारैः नोक्तं कृष्णादिशब्देषु अव्याप्तिः इत्युक्तं। कृष्णादिशब्देषु एव अव्याप्तिः इत्युक्तौ सर्वत्र अव्याप्तिः इति भाति। नास्ति, समीचीनं नास्ति। अतः प्रायुकार्थशब्देन प्रथमा नैव सिद्ध्यति। अतः कृष्णशब्दादपि प्रायुकार्थशब्देन प्रथमा नैव सिद्ध्यति। कृष्णशब्दात् प्रायुकार्थशब्देन प्रथमा नैव सिद्ध्यति इति कथनेन प्रयासः कृतः ग्रन्थकारेण। द्वितीयः अंशः अस्ति किल, तेन क्रियताम् इति प्रयासः कृतः। समीचीनं। लिङ्गभाने प्रथमा भवति इति प्रयासः कृतः।
लिंगं भातं वा न वा हे भोः भातं परन्तु लिंगमात्रं न भातम् अतः अव्याप्तिरेव इत्युक्तम् द्वितीयेन अंशेनापि प्रथमा नैव सिद्ध्यति इत्युक्तं कुत्र उक्तं कृष्णादिशब्देषु अव्याप्तिः उक्तं कृष्णादिशब्देषु एव अव्याप्तिः इत्युक्तौ कुत्र लक्षणं भवति घटते इदम् अतः कृष्ण इदानीं लिङ्गाधिक्ये प्रथमा इत्यस्यापि उदाहरणमेव नैव लभ्यते इति वक्तव्यमस्ति किं केवलम् अव्ययानां प्रथमासिद्ध्यर्थमेव एवं सत्ता एव प्रातिपदिकार्थे स्वीकृतम् इति परन्तु एवं न्यासकर्तॄणाम् अयम् अभिप्रायः नास्ति भोः कैरपि एवं न क्रियते तदेव अव्ययानां यथा प्रथमा स्यात् ते तथा न वदन्ति ते तथा न वदन्ति प्रातिपदिकार्थे प्रथमा इत्यस्य तेषां काशिकाकाराणाम् अभिमतम् उदाहरणं केवलम् अव्ययम् इति तेषाम् अभिप्रायः अन्ये तेषां भवताम् अभिप्रायः परन्तु काशिकाकाराणाम् अयम् अभिप्रायः नास्ति भोः अयम् अभिप्रायः नास्ति यतः उच्चैः नीचैः इति पदैः साकम् अन्येभ्यः पदेभ्यः अपि कृष्णादिशब्देभ्यः अपि प्रथमा अभिमता किल अपि च यदि प्रायोगिकार्थे प्रथमा इत्यंशः केवलं तावन्मात्रप्रयोजनकं स्यात् तर्हि तद्व्यर्थमेव अव्यादाप्सुपः इति ज्ञापकेनैव प्रथमासिद्धेः समीचीनम् एवञ्च तत् किं मुख्यं प्रयोजनं भवितुं नार्हति यदि कृष्णादिशब्दाः उदाहरणम् इत्युक्त्वा अव्ययान्यपि उदाहरणम् इत्युक्तौ तु अन्यागतिः आनुषङ्गिकं प्रयोजनम् इदं स्यात् इदमेव मुख्यं प्रयोजनम् इदमेव अस्ति प्रयोजनान्तरमेव नास्ति इत्युक्तौ अयम् अंशः व्यर्थः एव समीचीनम् एवञ्च इदानीं कृष्णादिशब्देभ्यः अव्याप्तिः इति कथनेन ग्रन्थकारेण कथितं तेन किं ज्ञायते इत्युक्तौ नाम लिङ्गमात्रे प्रथमा इत्यस्य उदाहरणम् इदं भवितुम् अर्हति इति भाति स्त्री पुमान् नपुंसकम् इत्येव भाति अन्यत् किमपि उदाहरणं नैव लभ्यते एतत् पदत्रयम् एतत् समानार्थकं पदान्तरम् अस्ति चेत् तदपि भवितुम् अर्हेत् स्त्री पुमान् नपुंसकम् इत्यत्र तु अयं विषयः लिङ्गं भासते लिङ्गाधिकतया तत्र यथा कृष्णत्वम् अत्र स्त्रीत्वम् इति स्त्रीत्वमेव लिङ्गं समीचीनम् अतः अत्र इदम् उदाहरणं भवितुम् अर्हति इति भाति अत्र इदम् अत्यन्तं मुख्यं मतं काशिकाकाराणां मतम् इत्युक्तौ इदमपि मुख्यं मतं तस्य निराकरणं कृतम् एकवारम् अनुवादः काशिकाकाराणां मतम् मतस्य अनुवादः कर्तव्यः भवद्भिः किञ्चित् कथनानन्तरं पाठानन्तरं भवताम् अवकाशं दास्यामि इतरेषां विद्यार्थिनां सौकर्याय अनुवादं कुर्वन्तु अनन्तरं वदन्तु चिन्ता नास्ति अत एव भवतां कृते आलोचयन्तु इत्युक्तं मया वदन्तु किमुच्यते यथा स्त्रीत्वं तत्र भासते सन् इति प्रातिपदिकार्थः अस्ति तदपेक्षया स्त्रीत्वं लिङ्गम् अधिकतया भासते तद्वत् तत्र व्यक्तिरपि न भासते तत्र स्त्रीत्वं स्त्रीत्वं यथा भासते तत्र व्यक्तिरपि भासते तर्हि लिङ्गापेक्षया व्यक्तिरपि अधिका सञ्जाता समीचीनं प्रश्नः समीचीनः अस्ति व्यक्तिः अधिकतया भासते समीचीनमस्ति परन्तु पूर्वोक्तारीतिः ग्रन्थकारोक्तारीतिः अन्या तत्र प्रातिपदिकार्थः अस्ति तटः तटी तटम् इति उदाहरणं दत्तं कौमुदीकारैः दीक्षितैः लिङ्गमात्रे प्रथमा इत्यस्य तटः तटी तटम् इति उदाहरणं दत्तं तेषाम् अभिप्रायः
अत्र तु नियततया लिङ्गं न भासते अतः समीचीनं प्राविकार्थः अस्ति नीतोपस्थितिकः प्राविकार्थः नीतोपस्थितिकः प्राविकार्थः भोः तदपेक्षया लिङ्गमधिकतया भासते इति कृत्वा प्रातिपदिकार्थमात्रं नास्ति इति कृत्वा तैः तत्र गतम् इदानीम् अत्र अयं विशेषः अयं प्रातिपदिकार्थोऽपि नास्ति ज्ञातं सन् इति प्रातिपदिकार्थः तु तत्र वर्तते सन्निति प्रतीतिः नैव भवितुमर्हति इति उक्तं किल सन्निति प्रतीतिः लिङ्गसङ्ख्याद्यनन्विते अर्धे एव इत्युक्तं किल अन्यथा कृष्णः इत्यत्रापि नैव क्लेशः स्त्री इति पर्यन्तं किमर्थम् समीचीनं कृष्णादिशब्देष्वेव अयं क्लेशः किमर्थं तत्रापि घटते तत्र सन्निति अत एव विलक्षणारीतिः इयं विलक्षण तत्र किमुक्तं सन्नित्याकारकप्रतीतिरेव न सम्भाव्यते कृष्णादिशब्देभ्यः इति तैरुक्तं कुतः न सम्भाव्यते कुतः न भवति कृष्णस्सन्नितिः प्रतीतिः नास्ति वा सन्नित्याकारकप्रतीतेः विलक्षणः अर्थः एतैः उक्तः समीचीनं लिङ्गसङ्ख्याद्यनन्वितः अर्थः इत्युक्तं तादृश अर्थ एव सन्नित्याकारकप्रतीतौ विषयः इत्युक्तम् अतः प्रातिपदिकार्थोऽपि नास्ति अत्र एवमेव गतिः इदानीं प्रातिपदिकार्थे प्रथमा मात्रपदं त्यज्यते चेत् प्रातिपदिकार्थे प्रथमा इत्यंशेनैव तटादिशब्देभ्यः प्रथमा सिद्धा एवम् अत्र प्रातिपदिकार्थे प्रथमा इति काशिकाकारैः यदुक्तं प्रातिपदिकार्थे इत्यस्य अर्थः उक्तः मात्रपदस्य त्यागेपि प्रथमा सिद्ध्यति वा तटादिशब्देभ्यः समीचीनम् अत्यन्तं विलक्षणं मतमिदं भोः काशिकाकारैः प्रदर्शितम् अत्यन्तं विलक्षणं समीचीनं एवं तदेव मया उक्तं यत्र लिङ्गमेव प्रवृत्तिनिमित्तं भवति श्रीत्वमेव प्रवृत्तिनिमित्तं भवति इति भाति तदेव उदाहरणं वक्तुं शक्यते इति भाति यत्किमपि आलोचितं वा अत्रस्थैः ये अस्माकं मित्राणि सन्ति अनुपस्थिताः साक्षात् परोक्षम् उपस्थिताः किमपि आलोचितं वा अस्मिन् विषये आलोचितं चेत् आगच्छन्तु भोः अस्माभिः एवम् आलोचितं भवन्तोपि आलोचयन्तु भवतु अनन्तरं भवन्तः अनुवादं कर्तुम् अर्हन्ति एकेन वा द्वाभ्यां वा अनुवादः कर्तव्यः अस्ति भवतु इदानीं यदपि प्राचा व्याख्यातम् इति मतान्तरं भोः यदपि प्राचा व्याख्यातमिति इदं प्रक्रियाकौमुद्याम् अस्ति इति वदन्ति तत्रापि प्रसादव्याख्यायाम् एवमस्ति इति वदन्ति पश्यामः नाम प्रक्रियाकौमुदी व्याख्याकारेण उक्तमित्युक्तौ प्रक्रिया मूलकारस्यापि अयम् अभिप्रायः इत्येव किल मया मूलस्य व्याख्यानं क्रियते चेत् मम अभिप्रायः कः मूलस्य मूलकर्तॄणां मूलभागकर्तॄणाम् अयमेव अभिप्रायः इति किल भिन्नतया व्याख्यानं क्रियते वा तेषाम् आचार्याणाम् अन्यः अभिप्रायः मम अयं भिन्नः अभिप्रायः इत्युच्यते वा तदानीं व्याख्यानं न भवति स्वतन्त्रग्रन्थः भवति यदपि प्राचा व्याख्यातं पश्यन्तु भो इदमपि अत्यन्तं विलक्षणतया भाति इदमपि मतं नाम एतेषाम् अयं प्रयासः भोः एतेषां सर्वेषाम् अयं प्रयासः उच्चैः नीचैः इति एतेषां शब्दानां यथा सङ्ग्रहः भवति तदा यत्नः कृतः परन्तु कृष्णादिशब्दविषयः कः इति
तत्र गतिः कीदृशी इति तु त्यक्तं वस्तुतः। तत्र वाक्यपठनेनैव अयं विषयः ज्ञायते। पश्यन्तु, यदपि प्राचा व्याख्यातं यत्र अर्धान्तर अनपेक्षया शब्दप्रवृत्तिः, समीचीनं। यस्मिन् धर्मे यस्मिन् अर्धान्तरम् अनपेक्ष्य शब्दस्य प्रवृत्तिः भवति सः सर्वः प्रातिपदिकार्थः। शब्दप्रवृत्तिनिमित्तम् इत्युक्ते, नाम शब्दप्रवृत्तिनिमित्तम् इत्यर्थः, शब्दस्य प्रवृत्तिनिमित्तम्। एतेषाम् अभिप्रायः इदानीं उच्चैस्त्वम् इति एकः धर्मः, समीचीनं। यं धर्मं पुरस्कृत्य अर्धान्तर अनपेक्षया, तत्र अर्धान्तर अपेक्षा नास्ति, अर्धान्तर अनपेक्षया शब्दप्रवृत्तिः स सर्वः प्रातिपदिकार्थः शब्दप्रवृत्तिनिमित्तम् इति। तैरेव समन्वयः क्रियते। यथा उच्चैः नीचैः इति, उच्चैः नीचैः इति उदाहरणम्। अलिङ्गसङ्ख्यावेतौ जात्याद्याहतुः इत्यन्वयः, समीचीनम्। अलिङ्गसङ्ख्यावेतौ अलिङ्गसङ्ख्यावेतौ शब्दरत्नं पठितं मया। केवलं जात्यादि निरपेक्षं स्वार्थमाहतुरिति, समीचीनम्। उच्चैः नीचैः इति अव्यययोः विषये विचारः क्रियते भोः। अत्र एकं किं स्थापितं चेत् सर्वत्र योजयितुं शक्यते इति एतेषाम् अभिप्रायः। तदपि सत्यम्। एतौ अलिङ्गसङ्ख्यावेतौ केवलं जात्यादि आहतुः इत्यत्र अन्वयः भोः। जात्या तत्र ग्रन्थः कथमस्ति, केवलं जात्यादि निरपेक्षं स्वार्थम् आहतुः इति। तत्र किं जात्यादि निरपेक्षम् इति तथा पठनं मास्तु। केवलं जात्यादि निरपेक्षं स्वार्थम् एते अव्यये आहतुः, समीचीनं। केवलं धर्ममेव आहतुः। जातिः इत्युच्यते, जातिः इत्युक्तौ प्रवृत्तिनिमित्तम् इत्यर्थः, धर्मम् इत्यर्थः। अत्र शब्दरत्नं पश्यन्तु, अथवा इदं समापयामः, मनोरमां समापयामः। एवञ्च इदं केवलं किं धर्ममेव आहतुः, एतानि अव्ययानि आहुः धर्ममेव, तदपि न प्रवृत्तिनिमित्तमिह प्रकारीभूय भासते। इदम् अत्यन्तं प्रधानम् इदानीं खण्डने। केवलं प्रवृत्तिनिमित्तमेव भासते तज्जन्यप्रतीतौ, तादृश उच्चैरित्यादि शब्दजन्यप्रतीतौ केवलं प्रवृत्तिनिमित्तमेव भासते इति तेषाम् अभिप्रायः। तर्हि घटादिशब्देभ्यः का गतिः इत्यपि प्रश्नः तथैव अस्ति, तथैव अस्ति। पश्यामः, तत् पश्यामः अनन्तरम्। अत्र समन्वयः किं वदन्ति, तदपि न प्रवृत्तिनिमित्तमिह प्रकारीभूय भासते। अत्र प्रवृत्तिनिमित्तं प्रकारतया भासते। प्रकारता कथं भवति, कथम् अत्र प्रकारता कदा सिद्ध्यति? अन्यत्र विशेषता सद्भावे एव, विशेषतायाः सद्भावे एव अत्र प्रकारता भवति। प्रवृत्तिनिमित्तं स्वतन्त्रतया न भाति भोः, प्रकारतया भाति। प्रकारतया इत्युक्तौ विशेषता सापेक्षं, नाम अन्यत्र विशेषता अस्ति, अन्यत्
किञ्चित् अस्ति इति ज्ञायते। केवलं अर्थान्तरमनपेक्षया शब्दप्रवृत्तिः इति कथं वक्तुं शक्यते? ज्ञातम्? तदपि न। प्रवृत्तिनिमित्तमिह प्रकारीभूय भासते, तथा च तन्मात्रबोधः असम्भवी। समीचीनं। केवलं प्रवृत्तिनिमित्तविषयकः बोधः असम्भवी। व्यक्त्या साकमेव तद्भासते। स्वविशेष्येण व्यक्त्या साकमेव तद्भासते। तथा च तन्मात्रबोधः असम्भवी। समीचीनं। केवलं प्रवृत्तिनिमित्तविषयकबोधः असम्भवी। यदि सोऽपि इष्टः प्रवृत्तिनिमित्त्या साकं भवतु, सोऽपि इष्टः, परन्तु अस्माकम् अभिमतं किं? प्रवृत्तिनिमित्ते वाच्ये प्रथमा। समीचीनम्। अन्यद् भासते इति किल भवद्भिरुच्यते, भासताम्। अस्माभिः प्रथम अत्रैव दृष्टिः स्थापनीया। कुत्र प्रथमा क्रियते? प्रवृत्तिनिमित्ते वाच्ये। एवं चेत् यदि सोऽपि इष्टः तर्हि घटादिशब्देभ्योऽपि स्यात्। तर्हि घटादिशब्देभ्यः अपि एवमेव स्यात्, प्रवृत्तिनिमित्ते वाच्ये। नाम घटशब्दस्य कस्मिन् अर्थे प्रथमा इदानीं? घटत्वे अर्थे। समीचीनं। यदा उक्तं तदा संख्याकारकाद्यनन्वय एव स्यात्। इदानीं किं केवलं प्रवृत्ति व्यक्तिः भासते चेत् तत्र किं संख्याकारकादीनाम् अन्वयः घटते। समीचीनं। कृष्णं पश्यति इति प्रयोगः भोः, कृष्णः वर्तते इति भोः, कृष्णः गच्छति इति प्रयोगः भोः, कृष्णत्वं गच्छति इति अर्थः स्यात्। तद् इष्टं वा? अनेके बालाः गच्छन्ति इत्यर्थे बालाः गच्छन्ति इति प्रयोगः कर्तव्यः। बालशब्दस्य बालत्वम् अर्थः। अतः एतेषां मते अयं क्लेशः। एतैः किमर्थम् इदं मतं प्रतिपादितम् इत्युक्तौ एतेषां दृष्टौ इदमेव अस्ति, किम् उच्चैः नीचैः इत्यादि अव्ययेभ्यः प्रथमासाधनमेव एतेषां प्रधानं किं लक्ष्यमस्ति। तदपि न। प्रवृत्तिनिमित्तमिह प्रकारीभूय भासते, तथा च तन्मात्रबोधः असम्भवी। समीचीनं। यदि सोऽपि इष्टः भासताम्, अस्माकं किमपि तत्र किम् आस्था अस्ति, भासताम्। यदि सोऽपि भासतां भासताम् इत्युक्तौ एवं चलति वा, किं भवति इति आलोचय इति। यदि सोऽपि इष्टः तर्हि घटादिश यतः सर्वदा इष्टापतिः इष्टापतिः नैव वक्तव्यं भोः। मया एकः प्रश्नः क्रियते भवतां कृते, इष्टापतिः इति उच्यते चेत् भवद्भिः समाधानं भवति वा तत्? इदानीं किमपि वक्तुम् अहं न प्रभवामि, किमपि इतः अन्यत् प्रष्टुं न प्रभवामि अहं। मया प्रश्नः क्रियते, सर्वदा भवती किमुच्यते? भोः इष्टापतिः भोः। अतः ग्रन्थकाराणाम् अयं किम् इयं रीतिः चलति, अस्माकं न इयं रीतिः न चलति। मया पृच्छते चेत् भवद्भिः इष्टापतिः इति नैव वक्तुं, यदि नैव वक्तव्यं। यदि समाधानं तत्र मनसि बुद्धौ आगच्छति चेत् वक्तव्यम्, अन्यथा अन्येषाम् अवकाशः दातव्यः। भवतु। एवञ्च तदेव समाधानम् आगतं। यदि सोऽपि इष्टः, इष्टापत्तिः
इति सोऽपि इष्टः स्यात् तर्हि घटादिशब्देभ्योऽपि स्यात् घटादिशब्देभ्योऽपि एवमेव प्रथमा विभक्तिः स्यात् तदानीं संख्याकारकाद्यनन्वय एव स्यात् समीचीनं संख्याकारकादीनाम् अन्वयः न स्यात् इति पुनः एकं मतं भोः इदम् अयं द्वितीय खण्डने नाम सूत्रार्थसमाप्त्यनन्तरम् इदं द्वितीयं मतं समीचीनं भवन्तः एवं मनसि स्थापयन्तु काशिकाकाराणां मतं प्रथमं यत्तु प्राचोक्तमिति द्वितीयं प्रक्रियाकौमुदीकाराणां यदपि प्राचाव्याख्यातमिति द्वितीयं मतम् इदानीं शब्दरत्नं पठामः किमुक्तं मनोरमायां यदपि प्राचाव्याख्यातं यत्र अर्धान्तर अनपेक्षया शब्दप्रवृत्तिः सः सर्वः प्रातिपदिकार्थः शब्दप्रवृत्तिनिमित्तमिति यावत् यथा उच्चैः नीचैरिति अलिङ्गसङ्ख्यावेतौ इति समीचीनम् ग्रन्थकारैः मनोरमाकारैः किमुक्तम् अलिङ्गसङ्ख्यावेतौ केवलं जात्यादि इति अन्त्ययोजनीयम् इति मया उक्तं केवलं निरपेक्षम् इति पदद्वयमस्ति केवलमित्यस्य अनाश्रितमित्यर्थः भोः आश्रयरहितमित्यर्थः समीचीनम् आश्रयः नास्ति तत्र उच्चैः नीचैः इत्यादौ धर्मः भासते परन्तु आश्रयः न भासते आश्रयरहितम् अनन्तरं किमुक्तं विशेषणद्वयमस्ति केवलं जात्यादि इति अन्ते योजनं जात्यादि स्वार्थमिति अन्ते केवलं निरपेक्षम् इत्यपि पदान्तरमस्ति लिङ्गादि निरपेक्षं समीचीनं केवलं नाम अनाश्रितम् आश्रयरहितम् अनन्तरं निरपेक्षं नाम लिङ्गादि निरपेक्षं स्वार्थं जात्यादि आहतुः समीचीनं शब्दरत्नकारैः तत् सम्यक् व्याख्यातमस्ति पश्यन्तु अलिङ्गसङ्ख्यावेतौ अलिङ्गेति अलिङ्गसङ्ख्यावेतौ केवलं नाम अनाश्रितं केवलमित्यस्य व्याख्या आश्रयरहितं निरपेक्षं नाम लिङ्गादिनिरपेक्षं स्वार्थं जात्यादि आहतुः इत्यन्वयः समीचीनं किञ्चित् क्लिष्टान्वयः अस्ति दूरान्वयः इत्युच्यते किञ्चित् क्लिष्टान्वयः अस्ति तत्र एवम् अन्वयः इतः प्रागपि मया दर्शितं कुत्रचित् एवम् अस्ति इति अतः पठने एव क्लेशः पठनं सम्यक् अस्ति चेत् तत् किं प्रथमस्तरे एव किञ्चित् ज्ञानं भवति अवबोधः भवति पठनमेव सम्यक् नास्ति चेत् बहु क्लेशः अतः सम्यक् अन्वयः कृतः शब्दरत्नकारैः जात्याद्याहुतुः इत्यन्वयः भोः भाष्यकृता वा सम्यक् न तत्र मैक् मध्ये वदन्तु भोः दूरान्वयः तत्र अपि आश्रितः आसीत् कुत्र प्रातिपदिकग्रहणस्य सूत्रोपक्रमे संख्या विध्येकवाक्यतया तत्र महान् क्लेशः अस्ति इदं प्रातिपदिकग्रहणस्य इति पदं तत्र आनेतव्यं समीचीनम् अत एव मया उच्यते ग्रन्थकाराः प्रौढ्या वदन्ति कदाचित् सर्वदा न वदन्ति प्रौढ्या कदाचित् वदन्ति अतः तत्र अन्वयः सम्यक् ज्ञात्वा अन्वयः कर्तव्यः भवति अन्यथा किं भवति जात्यादिनिरपेक्षम् इत्यस्ति जात्यादि इति मध्ये किमर्थं भोः विशेषणानि उच्यन्ते त्वया कदा विशेष्यं वक्तव्यं भोः विशेषणसमाप्त्यनन्तरं किल नीलः पीतः शुक्लः मध्ये घटः इति योज्यते चेत्
कदा वक्तव्यं नीलः शुक्लः अनन्तरं वद घटः इति मध्ये एकवारं घटः इति उक्त्वा त्यक्त्वा एवमेव अनुवृत्तिः क्रियते चेत् कथं बोधः भवति एवमेव अत्र अयं क्लेशः अस्माकं तेषां तु क्लेशः नास्ति प्रौढानां तेषां क्लेशः नास्ति क्लेशः नास्ति इति कृत्वा एव किल शब्दरत्नकारैः एवं सुलभतया व्याख्यानं कृतं तेषामपि क्लेशः स्यात् तर्हि किं प्रमाणं भवति अस्माकं तु शब्दरत्नमेव प्रमाणं यदि शब्दरत्नकाराणामपि क्लेशः स्यात् चेत् तर्हि किं प्रमाणं तेषां ते ज्ञानिनः अतः ते ज्ञातुं प्रभवन्ति अस्माकं तु बालानां एवं रीत्या अन्वयः कार्यः इति सूच्यते अलिङ्गसङ्ख्यावेतौ केवलम् अनाश्रितं निरपेक्षं लिङ्गादिनिरपेक्षं स्वार्थं जात्याद्याहतुः इति अन्वयः जातं भोः तथा तन्मात्रबोधः असम्भवी अत एव भोः अस्माभिः उक्तं भैरव्यामपि उच्यते भोः सम्यक् अस्माभिः सम्यक् गृहीतं तत्र पश्यन्तु इत्यन्वय इति जात्यादि आहतुरित्यन्वयः इति अनेन जात्यादीति निरपेक्षमिति च भिन्ने पदे इति ध्वनितं समीचीनं भैरव्यां दृष्टम् इत्यन्वय इति प्रतीकां स्वीकृत्य समीचीनमुक्तम् अन्यथा अनेन जात्यादि इति निरपेक्षमिति च भिन्ने पदे इति ध्वनितं मया उक्तं किल अन्यथा एवं वयं पठामः जात्यादि निरपेक्षमिति तदानीम् अर्थ एव न बुध्यते समीचीनम् एकत्र जात्यादिः बुध्यते इत्युक्तम् इदानीं जात्यादि निरपेक्षम् इत्युक्तौ किं भवति समीचीनम् अस्माभिः यदुक्तं तत्र समीचीनं भैरवीकारेणापि नाम अयं संशयः अवश्यम् आगच्छति इति भैरवीकारेणापि उक्तम् इदानीं प्रवृत्तिनिमित्तमात्रबोधः असम्भवी इत्युच्यते नाम यतः शब्दरत्ने पश्यन्तु असम्भवी इति प्रकारतायाः विशेषता निरूपितत्वात् विशेषता निरूपिता प्रकारता समीचीनम् अतः विशेषतावाचकं विशेष्यवाचकं पदमपि अस्ति विशेषतारूपधर्मवाचकं पदमपि अस्ति एवञ्च तन्मात्रबोधः इति नैव वक्तव्यं ज्ञाने अयमेकः धर्म एव भासते इति नैव वक्तव्यम् इदानीं यदि सोऽपि इष्टः तन्मात्रबोधोऽपि इष्टः केवलं तन्मात्रे प्रथमा क्रियते तन्मात्रबोधः अस्माकम् इष्टः चेत् तर्हि घटादिशब्देभ्योऽपि स्यात् घटादिशब्देभ्यः प्रथमा केन कर्तव्या भोः प्रायोगिकार्थे प्रथमा इत्यनेनैव कर्तव्या उच्चैः नीचैः इत्युक्तौ इत्यत्र यादृशी रीतिः त्वया प्रदर्शिता तादृशी रीतिरेव अत्रापि अनुसर्तव्या तत्र एका रीतिः अत्र अन्या रीतिः इत्यस्ति वा नास्ति समीचीनम् अतः घटादिशब्देभ्योऽपि स्यात् यदि सोऽपि इष्टः तर्हि घटादिशब्देभ्योऽपि स्यात् तदानीं संख्याकारकाद्यनन्वय एव स्यात् आदिपदमस्ति लिंगपदं त्यक्तं तत् योजितं शब्दरत्नकारेण आदिना लिंगं कारकादीति आदिना लिंगम् इदानीं भैरव्यां कश्चन विशेषः प्रतिपादितः अस्ति इदानीं प्रातिपदिकपदेन प्रथमतः निर्विकल्पकज्ञानं जायते अनन्तरं सविकल्पकं ज्ञानं समीचीनं तत्र विशिष्टबुद्धौ
विशेषणज्ञानम् आवश्यकं समीचीनं दण्डज्ञाने सति दण्डवान् पुरुषः इति ज्ञानं जायते दण्डीपुरुषः इति ज्ञानं जायते समीचीनं विशिष्टज्ञानात् प्राक् अवश्यं विशेषणज्ञानम् आवश्यकं विशेषणज्ञानाभावे विशिष्टबुद्धिः नैव जायते विशिष्टबुद्धौ विशेषणज्ञानं कारणम् अत एव निर्विकल्पकज्ञानं स्वीकृतं किमर्थं निर्विकल्पज्ञानं स्वीकृतं प्रत्यक्षं निर्विकल्पकं सविकल्पकञ्च किमर्थं निर्विकल्पकं जायते सविकल्पकं जायते निर्विकल्पकज्ञानं विशेषणज्ञानं तत् समीचीनम् अनन्तरं विशेषणज्ञानम् अस्ति इति कृत्वा विशिष्टबुद्धिः जायते सविकल्पकज्ञानं जायते समीचीनम् अतः किञ्चिदिदम् इति ज्ञानं वस्तुतः ज्ञानस्य आकारः एव नास्ति निर्विकल्पकज्ञानस्य आकारः नास्ति परन्तु यदि आकारः वक्तव्यः चेत् किञ्चिदिदम् इति वक्तव्यं यथा किञ्चिदिदं तर्कसङ्ग्रहेपि एवमेव उक्तं यथा किञ्चिदिदम् एवञ्च इदं ज्ञानं किं भवति विशेषणज्ञानं भवति अनन्तरं सविकल्पकज्ञानम् इदानीं तत्र प्रकारता नैव भासते समीचीनं प्रकारता नैव भासते विशेष्यता नैव भासते संसर्गता नैव भासते एताः त्रयः भासन्ते इति वक्तव्यं ज्ञाने अयं घटः इति ज्ञानमस्ति प्रकारता घटत्वनिष्ठा प्रकारता घटनिष्ठा विशेष्यता एवं घटघटत्वयोः यः संसर्गः तन्निष्ठा संसर्गता इति विषयतात्रयं परन्तु निर्विकल्पकज्ञाने एताः त्रयः अपि विषयताः न भासन्ते काचिदन्या विषयता भासते चतुर्थी सा विषयता सा कीदृशी इत्युक्तौ केनापि वक्तुं नैव शक्यते काचित् विषयता भासते इत्युक्तं किमर्थं वक्तव्यम् इदं वक्तुं शक्यते किं ज्ञानत्वसम्पादनार्थं समीचीनमुक्तं ज्ञानं सविषयकं भवति किल समीचीनमुक्तं भोः ज्ञानं सविषयकं भवति निर्विकल्पकमपि ज्ञानं सविषयकं कयाचित् विषयतया भाव्यं समीचीनमुक्तम् एवञ्च तत्र अवश्यं विषयता भासते इति वक्तव्यं ज्ञानत्वसम्पादनार्थं परन्तु एषा विषयता चतुर्थी या विषयता अस्ति सा प्रकारता नास्ति विशेषता नास्ति संसर्गता नास्ति अन्या काचन विषयता इत्युक्तम् एवञ्च इदानीं तदेव किमुक्तं प्रातिपदिकजन्य न च भैरव्यां न च प्रातिपदिकजन्य निर्विकल्पके प्रवृत्तिमात्रस्य भानं स्यात् प्रवृत्तिमात्रं भातं समीचीनं धर्ममात्रं किञ्चिदिदम् एवं रीत्या किञ्चित् धर्ममात्रं भातं व्यक्तेः भानमेव नास्ति एवञ्च केवलं प्रवृत्तिनिमित्तविषयकं ज्ञानमेव असम्भवी इति ग्रन्थकारेण उक्तम् इदं सम्भवि किल इति एतेषाम् अभिप्रायः इत्युक्तौ भोः तदेकमेव वा प्रातिपदिकजन्यं ज्ञानमित्यु प्रातिपदिकजन्यज्ञानस्य स्मृतिरूपता शाब्दबोधरूपता वा उभयधापि विशेष्य विशेषण उभयविषयकत्वस्य अनपायात् तत्र प्रत्यक्षात्मकं ज्ञानं तत्र भवद्भिः एवम् उक्तम् इदं तु यत्र स्मृतिरूपं ज्ञानं स्वीक्रियते अथवा शाब्दबोधः स्वीक्रियते तत्र विशेष्य विशेषण उभयविषयकत्वस्य अनपायात् अवश्यं भासते एव एवञ्च प्रकारता मात्रमिति प्रवृत्तिनिमित्तं भासते प्रकारतया भासते प्रवृत्तिनिमित्तमात्रमिति नैव वक्तुं शक्यते समीचीनं किञ्चित् योजयित्वा पठन्ति चेत् सम्यक् भवति एवञ्च विशेषता निरूपितत्वात् विशेषतायाः अपि भानम् अस्ति नाम विशेषतायाः भानम् अस्ति इत्युक्तौ को अर्थः विशेषवाचकपदमपि तत्र अस्ति विशेष्यमपि भासते व्यक्तिरपि भासते
कारकाद्यनन्वये एव स्यात् आदिना लिङ्गम्। एतावत्पर्यन्तं प्रक्रियाकाराणाम् इदानीं अन्यत् मतं भोः। इदानीं यदपि द्रोणपरिमिते व्रीह्यादौ घटादिशब्देभ्यः प्रथमसिद्ध्यर्थम् अन्यारीतिः आश्रियते इति उक्तं खलु? नहीं, यदि सोऽपि इष्टः इत्युक्तौ कोऽर्थः? प्रवृत्ति केवलं प्रवृत्तिनिमित्तमात्रविषयकः बोधः भवताम् अभिमतश्चेत् घटादिशब्देभ्यः अनेनैव अंशेन प्रथमा कर्तव्या किल? आमां। ते वस्तुतः केवलं घटत्वविषयकः बोधः नैव जायते भोः, व्यक्त्या साकमेव तादृशजातिविषयकः बोधः जायते, व्यक्त्या साकमेव। परन्तु इदानीं भवता किम् अङ्गीक्रियते? यदि केवलं तन्मात्रविषयकः बोधः भवताम् अभिमतश्चेत् तत्रापि एवमेव स्यात्। नाम सम्यक्तया न ज्ञायते अयं विषयः किं? प्रतिबन्ध्या समाधानं भोः, इदं केवलं प्रतिबन्ध्या समाधानं। घटशब्दात् प्रथमः भवति, प्रातिपदिकार्थे एव भवति एतेषां मते। प्रायोगिकार्थः नाम किम्? एतेषां तत् भवद्भिः प्रायोगिकार्थः एव भवति इत्युक्तौ येभिः प्रायोगिकार्थपदस्य कथं निर्वचनं कृतं तत् द्रष्टव्यं किल भवद्भिः? तद् भवद्भिः मनसि किं स्थाप्यते? सिद्धान्तः मनसि स्थाप्यते, तन्मास्तु। अत एव इतः पूर्वस्मिन् वादेपि अव्याप्तिः उक्ता तत्र। सन् इत्येतावन् मात्रं भासते, अत्रापि शब्देन प्रवृत्तिनिमित्तमात्रं भासते इति। यत्र व्यक्तिभानम् असम्भवी तदर्थम् एवमुक्तं भोः एभिः। उच्चैः नीचैः इत्यादि अव्यय सङ्ग्रहार्थम् एभिः उक्तम्। नाम प्रायिकार्थपदस्य एवं निर्वचनं कृतं किल, निर्वचनम् एवं कृतं किल। अव्यादि उच्चैः नीचैः इत्यादि अव्ययेभ्यः प्रथमासम्पादनार्थम् एवं रीत्या प्रयासः कृतः किल। निर्वचनम् एवं कृतं चेत् सर्वत्र तथैव निर्वचनं चलति किल। एवं भोः, पृथिव्याः लक्षणं गन्धवत्वम् इत्युक्तं, कुत्रचित् अव्याप्तिः इत्युक्तौ अव्ययलक्षणं विपरिणम्यते भोः, अन्यद् लक्षणम् उच्यते भोः इत्युक्तौ चलति वा? गन्धवत्वं लक्षणमिति आधारीकृत्य एव उपरि गन्तव्यं भवद्भिः। सद्यः इदं मया त्यज्यते भोः, अन्यल्लक्षणम् उच्यते भोः इति, इदं समाधानं वा? निर्वचनम् उक्तं चेत् तत् निर्वचनं किल तत्। एवञ्च प्रतिबन्ध्या समाधानमिदम्। उच्चैः इत्यादि शब्देभ्यः कथञ्चित् वक्तुं शक्येत प्रवृत्तिनिमित्तमात्रविषयकबोध, तत्रापि सम्भवः नास्ति इति एतैः उच्यते। यतः तैः किमुक्तं? यत्र प्रकारतया भासते इत्युक्तं। प्रकारतया भासते इत्युक्तौ अवश्यं व्यक्त्या भाव्यं, विशेषता निरूपकत्वं प्रकारतायाम् अवश्यमस्ति। प्रकारता निरूपिता विशेष्यता, विशेषता निरूपितत्वं प्रकारतायाम् अस्ति, प्रकारता निरूपकत्वमेव विशेष्यतायाम्। एवञ्च किमागतं विशेष्यतया अवश्यं भाव्यम् इति आगतम्। तन्मात्रबोधः इति तु नैव वक्तुं शक्यते इति खण्डितम् एतेषां मतम्। प्रतिबन्ध्यातेन इष्टः तन्मात्रविषयकबोधः अस्माकम् इष्टः इत्युक्तौ एवं चेत् घटादिशब्देभ्यः अपि एवं स्यात्। प्रायिकार्थे प्रथमा इत्येव भोः, तन्मात्रे प्रथमा इति आगतं किल, शब्दप्रवृत्तिनिमित्तमात्रे इत्यर्थः। अस्माकं तु नीतोपस्थितिकः प्रायिकार्थः, तस्मिन् अर्थे इति समीचीनमस्ति। इदानीं व्यक्तिः त्यक्ता, केवलम् अव्ययेभ्यः प्रथमासिद्ध्यर्थमेव एतावान् प्रयासः एभिः कृतः। परन्तु अस्य प्रयासस्य पर्यवसानं किं भवति इति एतैः न ऊहितमिति भाति। पर्यवसानं किं भवति इति सर्वत्र एवमेव। पूर्वपक्षस्य निराकरणं कृतं सर्वेषु शास्त्रेष्वपि एवमेव। पूर्वपक्षस्य निराकरणं कृतम् इत्युक्तौ कयाचित् युक्त्या पूर्वपक्षः निराक्रियते।
या युक्तिः सिद्धान्ते उक्ता सा युक्तिः पूर्वपक्षिणा न ऊहिता इत्येव किल तेन एवमपि युक्तिः ऊहिता चेत् कथं पूर्वपक्षः तेन कर्तुं शक्यते सर्वत्र एवमेव भवतु एतावत्पर्यन्तम् इदमेकं मतं जातं भोः एवमेव प्रक्रियाकौमुद्यां यदपि परिमाणग्रहणप्रयोजनं येभिः प्रदर्श्यते अत्रैव अनुवर्तते अयं भागः इति भावयन्तु अस्मिन्नेव वादे अयं भागः इति भावयन्तु इदानीं किमुच्यते परिमाणग्रहणस्य प्रयोजनवर्णनार्थं येभिः कश्चन प्रयासः कृतः अस्माभिः तद् निराकृतमेव केवलं तत्र द्रोणोव्रीहिः इत्यत्र तादृशविलक्षणबोधार्थमेव सिद्धान्तकौमुद्यां परिमाणग्रहणस्य प्रयोजनम् उक्तं समीचीनं परन्तु सः अर्थः नैव अभिमतः वैयाकरणानां समीचीनं तादृशभेदसम्बन्धेन अन्वयः नाभिमतः अतः तत् खण्डितम् अतः अन्ते परिमाणग्रहणमपि नास्ति अर्थे प्रथम आदावेव निराकृतम् अर्धे लिङ्गे च प्रथमा इत्यत्रैव नास्ति परिमाणग्रहणम् अयं प्रायोगिकार्थ एव इति प्रतिपादितं नियतोपस्थितिकः मास्तु प्रायोगिकार्थ एव यदि अर्धे लिङ्गे च प्रथमा इति न्यासे नियतोपस्थितिकः इत्यस्ति तदानीमपि भासते अयं द्रोणविशेषवाचकः इत्युक्तौ सामान्यधर्मं विना विशेषधर्मं भासते वा कुत्रापि एं भोः घटत्वसामान्यं विना घटत्वं यदि न ज्ञातम् अयं नीलघटः इति वक्तुं शक्यते विशेषधर्मेण ज्ञानं भवति वा न अतः तत्र तदपि उपस्थितमिति तैः अङ्गीकृतं जातम् एतैः एतत् पदं संरक्षितुं प्रयासः कृतः तत्रैव क्लेशः तत्र किमुक्तं यदपि द्रोणपरिमिते व्रीह्यादौ द्रोणशब्दः व्रीह्यादौ प्रयोज्यते द्रोणपरिमिते द्रोणपरिच्छिन्ने व्रीह्यादौ द्रोणशब्दः प्रयोज्यते सोऽयम् इति अभिसम्बन्धात् प्रवर्तते समीचीनं तदेव उक्तं यदपि द्रोणपरिमिते व्रीह्यादौ द्रोणशब्दः सोऽयमित्यभिसम्बन्धात् प्रवर्तते एवञ्च इदानीं द्रोणशब्दः व्रीहिवाचकः जातः द्रोणपरिमितवाचकः जातः द्रोणपरिमितव्रीह्यादिवाचकः जातः एवञ्च इदानीं गौणं जातं समीचीनं तदपि तत्र गौणमुख्यन्यायात् न प्राप्नोति इदानीं गौणमुख्यन्यायात् प्रथमः न प्राप्नोति अयमपि दुर्बलः प्रश्नः व्युत्पादनार्थमेव एताः शङ्काः गौणमुख्यन्यायात् प्रथमः न प्राप्नोति कतः इदानीं कृष्णादिशब्देभ्यः बाधकं किमपि नास्ति कृष्णशब्दः कृष्णवाचकः अतः तत्र मुख्यमेव वदति सः शब्दः अतः तस्मिन् अर्थे प्रथमा सिद्धा अत्र तु अमुख्यं वदति गौणार्थं वदति द्रोणशब्दः द्रोणपरिमितं वदति अतः अत्र गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इति मुख्ये एव अर्थे किं प्रथमा विभक्तिः प्रवर्तते कृष्णादिशब्देभ्यः
द्रोणशब्दः गौणः द्रोणवाचकः भवति चेत् मुख्यः भवति, द्रोणपरिमितवाचकः अयम्, अतः अमुख्यः जातः। समीचीनं। तत्र गौणमुख्यन्यायात् न प्राप्नोति, एवञ्च गौणमुख्यन्यायात् तत्र प्रथमाविभक्तिः न प्राप्नोति इति परिमाणग्रहणम्। अतः परिमाणग्रहणम् उक्तं। परिमाणग्रहणम् उक्तं चेत् विधानसामर्थ्यात् तस्मिन् अर्थे परिमाणे अर्थे भवत्येव। परिमाणं नाम परिच्छिन्नं विधानसामर्थ्यात् तत्र परिच्छिन्नम् अर्थं स्वीकृतं, परिमितम् अर्थं, तस्मिन् अर्थे प्रथमार्थमेव इदम् उक्तं किल। अतः परिमाणग्रहणम् इति तेषाम् अभिप्रायः। नाम गौणप्रयोगनिर्वाहार्थं परिमाणग्रहणम् इति तेषाम् अभिप्रायः। तन्न भोः गौणमुख्यन्यायः कुत्र वर्तते? भोः गौणमुख्यन्यायः कुत्र वर्तते? पदकार्येष्वेव ज्ञायते, पदकार्येष्वेव न तु प्रातिपदिककार्येषु। पदकार्येष्वयं न्यायः न प्रातिपदिककार्येषु इति सिद्धान्तात्। अन्यथा सिंहो माणवकः इत्याद्यसिद्धिप्रसङ्गाच्च। इदानीम् एतैः इदं नालोचितं प्रधानदोषः। भोः गौणप्रयोगनिर्वाहार्थं भवतां परिमाणग्रहणम् अस्ति, सिंहो माणवकः इत्यत्र तत्र किमपि पदमस्ति वा? सदृशे इति पदमस्ति वा? परिमाणे इति वत् तत्र प्रथमा कथं भवद्भिः साध्यते? समीचीनम्। इदानीम् अत्र प्रायुकार्थमात्रे प्रथमा इति नैव सिद्ध्यति, अतः परिमाणमात्रे प्रथमा इति तस्य प्रयोजनस्थापनार्थं येभिः एवम् उक्तं भवतु। तर्हि सिंहो माणवकः इत्यत्र अत्रापि न प्रवर्तते। प्रायुकार्थे प्रथमा इति अंशेन सिंहशब्दः सिंहसदृशे गौणः अयं, सिंहसदृशवाचकः। भोः गौर्वाहीकः तं पाठया इति प्रयोगः। अयं वाहीका गौः तं पाठया इति। अत्र गोशब्दः गोत्वविशिष्टवाचकः नास्ति, गोसदृशार्थकः। वाहीकरूपार्थे गौणः अयं प्रयोगः। तत्र प्रथमा कथं सिद्ध्यति? समीचीनम्। अतः तत्र प्रथमायाः अनुत्पत्तिरेव दोषः। सिंहो माणवकः इत्यादि असिद्ध्यापत्तेश्च। अतः प्रथमः दोषः इयं परिभाषा गौणमुख्यपरिभाषा पदकार्येष्वेव प्रवर्तते। तत्र किञ्चित् पृच्छामि, कुतः गौणमुख्यन्यायः किं पदकार्यविषयकः किम् उदाहरणं भवितुम् अर्हति? इदानीं पश्यन्तु, बहवः विषयाः चलन्ति। गौणमुख्यन्यायः, पदकार्यविषयः। इदानीं शब्दरत्नं प्रति आगच्छामश्चेत् विशिष्टरूपोपादानविषया इत्यपि वदति। एते विषयाः अत्यन्तं विशिष्टाः विषयाः। केवलं तस्याः परिभाषायाः ज्ञानं भवति चेदेव इदं चलति, नो चेत् नैव घटयितुं शक्यते। ज्ञातुं शक्यते गौणमुख्यन्यायः कुतः पदकार्यविषयकः, उदाहरणं किम्? उदाहरणं किं ज्ञायते? अवतारिकाग्रन्थः भवद्भिः परिभाषासेकरः पठितः? तत्र अवतारिकाग्रन्थः कः? एतेषां कृते अयं प्रश्नः। कैरुक्तं? समीचीनं। महद्भूतश्चन्द्रमाः कुतः न भवति? किं तत्र को दोषः? अवतारिकाग्रन्थम् एकवारम् उपपादयन्तु। महद्भूतः तत् स्वीकुर्वन्तु। समीचीनम् उक्तं भवद्भिः। भवन्तोपि शोधछात्राः, सोपि शोधछात्रः।
शोध अत्र सर्वेपि शोधछात्राः एव वदन्तु भोः। महद्भूतश्चन्द्रमा इति तत्र अवतरणिका अस्ति। तत्र एवमस्ति यत् अमहान् महान् भूतः इति महद्भूतः। अत्र प्रश्नः एवमस्ति यत् अमहान् महान् भूतः नाम अत्र महत् शब्दः इदानीं आरोपित महत् शब्दस्य यः अर्थः मुख्य अर्थः तादृशार्थः अत्र नास्ति। तस्मात् अत्र आरोपितमहत्त्वविशिष्टः अत्र महत् शब्दस्य अर्थः इति अर्थः। तस्मात् अत्र महत् शब्दस्य इदानीं मुख्यार्थः नास्ति, नाम इदानीं निर्दिश्यमानं न भवति। तथा नास्ति। मौलिकः कश्चन प्रश्नः अस्ति, अहं वदामि, किञ्चित् शृण्वन्तु। महापुरुषः इति प्रयोगः। एकं प्रश्नं पृच्छामि। महाधनं महद्धनम् इति प्रयोगद्वयम्। को भेदः अनयोः? उभयमपि समासे एव, मया समासे एव प्रयुक्तः। उभयत्र अहं समासे एव प्रयुक्तः, व्यस्तं न प्रयुक्तं। महद्धनं महाधनम् इति समस्तमेव प्रयुक्तं मया। तर्हि तदानीं किं भवति? किं भोः? तर्हि किमागतं? तथा नास्ति भोः। इदानीं भवद्भिः एवं यत्र कर्मधारः अस्ति, यत्र कर्मधारः अस्ति तत्र आत्मं भवति। बहुरीहिः नास्ति वा? महच्च तद्धनमिति कर्मधारयश्चेत् तदा आन्मः तत् समानाधिकरणं, नाम समानाधिकरणं परं प्राप्यते, तदा तु आत्मं सिद्ध्यति। एवञ्च कस्मिन् अर्थे आत्मं सिद्ध्यति? तदा महाधनमिति रूपं भवति। कस्मिन् अर्थे? महच्च तद्धनम्। एक्सलेण्ट्, समीचीनमुक्तं। महच्च तद्धनञ्च, समीचीनमुक्तं। महच्च तत् धनञ्च इति विग्रहवाक्ये महच्छब्दस्य समानाधिकरणपदपरकत्वेन, नाम समानविभक्त्यन्तपदपरकत्वेन इत्यर्थः। समानविभक्त्यन्तपदपरकत्वेन आत्मम् आगतं, महाधनमिति जातं। महद्धनमिति कथं? समासे एव सोऽपि। तत्र द्वन्द्वसमासः कथञ्चित् कर्तुं शक्यते चेत्। महाधनमिति एकवचनं प्रयुक्तं। समीचीनं, बहु समीचीनमस्ति। भवतः सम्यक् आलोचितम्। आलोचनं वर्धताम्। समीचीनम् अस्ति, आलोचनं वर्धताम्। त्वया सामानाधिकरणं नास्ति चुवादनार्थं त्वया द्वन्द्वसमासः स्वीकृतः। रामश्च कृष्णश्च रामकृष्णः इत्यत्र रामकृष्णयोः सामानाधिकरण्यम् अस्ति इत्यर्थो वा? नास्ति। समीचीनमुक्तं। परन्तु तदानीं किं द्विवचनेन भाव्यं। महाधनम् इति एकवचनं प्रयुज्यते किल, तदानीमपि भवान् वक्तुमर्हति समाहारद्वन्द्वः स्वीक्रियते। भवतु, अयं विचारः अन्यत्र मार्गे गच्छति, तद् मास्तु। यतः किमपि आलोचयितुं शक्यते, परन्तु कुत्रचित् स्थापनीयं। यदा अन्यस्मिन् मार्गे गच्छामः, अयं सन्मार्गः नास्ति इत्युक्तौ, शास्त्रोक्तः मार्गः नास्ति इत्युक्तौ, कुत्रचित् गत्वा पुनः आगन्तव्यम् इतः। तत्रैव गच्छामश्चेत् तत्रैव नयति अस्मान्। अतः मास्तु, भवता द्वन्द्वः इत्युक्तं तत्रैव मास्तु। इदानीं महतां धनं महद्धनम्। इदानीं महत् धनमित्यत्र कुतः आत्मन्न भवति? समानाधिकरण्यं नास्ति। महच्छब्दस्य समानाधिकरणपदपरकत्वाभावेन आत्मन्न भवति, महद्धनमित्येव भवति। समीचीनमस्ति। इदानीं महद्भूतः चन्द्रमाः इति प्रयोगः। अमहान् महान् सम्पन्नः महद्भूतः
चन्द्रमाः इति प्रयोगः। एवं महत् इति प्रथमाविभक्तावेव अस्ति, भूतः इति पदमपि समानाधिकरणपदं परमस्ति। एवञ्च समानाधिकरणपदपरकत्वेन आत्वं कुतो न भवति? कुतो न भवति आत्वं? महद्भूतः चन्द्रमाः इत्यत्र महाचन्द्रः इति प्रयोगः भवति वा न वा? महाञ्चासौ चन्द्रश्च महाचन्द्रः इति जातं वा न वा? अथवा महाचन्द्रमाः इति वा भवतु। चन्द्रमस् शब्दः, महाञ्चासौ चन्द्रमाश्च, चन्द्रवाचक एव सः शब्दः, शान्तशब्दः। समानाधिकरणशब्दपरकत्वेन आत्मं जातं वा न वा? जातम्। एवमेव महद्भूतः चन्द्रमाः इत्यत्र आत्मं कुतो न भवति? समाधानं किम्? एवं भव? आरोपितं महत्वम् अस्ति इदमेकम्। अपि च समासघटकत्वे एव भवति भोः आत्मं। सर्वत्र आत्मं कुत्र भवति? समासे एव भवति। उत्तरपदे परे कर आत्मं कदा भवति? उत्तरपदे परे। उत्तरपदं कुत्र भवति भोः? समासे एव भवति। समासस्य चरमावयवे उत्तरपदं रूढम्। अतः उत्तरपदे परे इत्युक्तौ समासे एव अवश्यं समासेनैव भाव्यम्। इदानीम् अयं समासः महद्भूतः समानाधिकरणपदपरकत्वम् अस्ति, आत्मं कुतो न भवति? आरोपितं महत्वमिति। परन्तु उक्तम् इतोपि सम्यक् गौणमुख्यन्यायात् न भवति इत्यर्थः। अत्र आत्मं कुतो? इदं सर्वं किमर्थमित्युक्तौ तेन पदकार्येषु इयं परिभाषा प्रवर्तते इत्येतावत्पर्यन्तं गतं। प्रातिपदिककार्येषु न प्रवर्तते इति कृतं। कुत्र प्रवर्तते इति ज्ञायते चेत् प्रथमतः अस्याः परिभाषायाः कोऽर्थः कुत्र प्रवर्तते इति ज्ञायते चेत् अत्र प्रवर्तते अत्र न प्रवर्तते इति वक्तुं शक्यते। परिभाषा एव न ज्ञायते इत्युक्तौ गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति मया पृष्टं भो किमिदमिति। पाणिनिसूत्रमिति भवद्भिरुच्यते चेत् अष्टाध्याय्यां कुत्रचित् अस्ति भोः इदं पाणिनिसूत्रं भोः इति समाधानम् उच्यते चेत् मया किं वक्तव्यम्? इयं प्रातिपदिककार्येषु न प्रवर्तते पदकार्येष्वेव प्रवर्तते इति किं वक्तव्यम्? अतः सूत्रस्य अर्थः संक्षेपतः ज्ञातः। सूत्रस्य न, इयम् एका परिभाषा, परिभाषायाः अर्थः संक्षेपतः ज्ञातव्यः किल। अतः मया पृष्टं तदानीम् एतैः उक्तरीत्या पदकार्येष्वेव इयं परिभाषा प्रातिपदिककार्येषु इयं परिभाषा न प्रवर्तते ज्ञातुं शक्यते। इदं ज्ञायते चेत् प्रातिपदिककार्येष्वेव इयं परिभाषा प्रवर्तते इति ज्ञायते चेत् अनन्तरं शब्दरत्ने उच्यते विशिष्टरूपोपादानविषयत्वात् इति उच्यते। अनन्तरं ततोपि अग्रे वर्तमानः विषयः सः। अतः मया इदं पृष्टम्, इदं सम्यक् ज्ञातव्यम्। महद्भूतः चन्द्रमाः इत्यत्र कुतः आत्मं न भवति इत्युक्तौ गौणमुख्यन्यायात् न प्रवर्तते। अयं महच्छब्दः आरोपितमहत्ववाचकः। अमहान् महान् सम्पन्नः इत्युक्तं भोः, समीचीनं। यथा महापुरुषः इत्यत्र महच्छब्दः महत्ववाचकः। इदानीं तु वस्तुतः अयम् अमहान् महान् सम्पन्नः इत्युक्तं। वस्तुतः अत्र महत्वं नास्ति, आरोपितं। समीचीनम्। एवञ्च अयं शब्दः महच्छब्दः गौणः। समीचीनं। महापुरुषः, महावीरः, महाधनम् इत्यादि प्रयोगेषु महच्छब्दः मुख्यः, महत्वार्थकः। अतः तत्र सर्वत्रापि किम् आत्मं भवति। आन्महतः समानाधिकरण जातीययोः इति सूत्रेण
समानाधिकरणपदपर्कत्वेन आत्वं भवति। महद्भूतः इत्यत्र अयं महच्छब्दः आरोपितमहत्वार्थकः गौणः। गौणः इति कृत्वा समीचीनं। गौणे इदं कार्यं न प्रवर्तते, अतः महद्भूतश्चन्द्रमाः इत्येव वक्तव्यं, महाभूतः चन्द्रमाः इति नैव वक्तव्यम् इति एका स्थितिः। समीचीनं। गौणमुख्यन्यायात् अत्र इदम् आत्वं न प्रवृत्तम् इति। केचन एवं वदन्ति, एवमेव द्रोणशब्दादपि प्रथमा न भवति। समीचीनं। यत्र द्रोणः खारी आढकम् इत्यादिकम् उदाहरणमस्ति, तत्र द्रोणशब्दः द्रोणत्ववाचकः, मुख्यार्थः, मुख्यः अयं प्रयोगः। अतः तत्र प्रथमासिद्ध्यर्थं क्लेशः नास्ति। समीचीनम्। अयं प्रयोगः द्रोणोव्रीहिः इति प्रयोगः। अत्र द्रोणशब्दः द्रोण उभयवाचकः नास्ति। यदि अत्रापि द्रोणशब्दः द्रोणत्वविशिष्टवाचक एव स्यात् तर्हि कः क्लेशः? अत्रापि यदि द्रोणत्वविशिष्टवाचक एव स्यात् तर्हि कः क्लेशः भवतु? तथा नास्ति भोः। अभिधानभयः आपत्ति। परिमाणग्रहण अभावेपि अनावश्यकत्वेपि परिमाणग्रहण संरक्षणार्थं प्रयासं कुर्वन्ति वा? समीचीनं समीचीनम् उक्तम्। अयं मौलिकः विषयः भोः, अयं ज्ञातव्यः। अभेदान्वयः तत्र वक्तव्यः किल। द्रोणोव्रीहिः समानविभक्त्यन्तत्वेन प्रथमाविभक्त्यन्तत्वेन तत्र अभेदान्वयः वक्तव्यः। यदि यथा द्रोणः खारी आढकम् इत्यादि उदाहरणेषु द्रोणशब्दः द्रोणत्वविशिष्टवाचकः, अतः तस्मात् प्रथमा सिद्ध मुख्यः सः शब्दः। इदानीं तु द्रोणोव्रीहिः इति अयं द्रोणशब्दः द्रोणत्वविशिष्टवाचकः नास्ति। यदि अत्रापि द्रोणत्वविशिष्टवाचकः स्यात् तर्हि अभेदान्वयः कथं युज्यते? व्रीहिणा अभेदान्वयः नैव वक्तुं शक्यते। द्रोणाभिन्नः न हि व्रीहिः। द्रोणः परिमाणं, व्रीहिः परिच्छेदकं, तत्तु परिच्छिन्नं। परिच्छेदकपरिच्छिन्नयोः अभेदः भवति वा? न भवति। अभेदान्वयः न भवति। अतः तत्र द्रोणशब्दस्य कुत्र लक्षणा उक्ता? अभेदान्वयबोधार्थं द्रोणपरिमिते। समीचीनम्। इदानीं समीचीनं जातम्। अभेदान्वयबोधसिद्ध्यर्थं तत्र द्रोणोव्रीहिः इति प्रयोगसिद्ध्यर्थं सम्पत्त्यर्थम् उपपादनार्थं तत्र द्रोणशब्दस्य द्रोणपरिमिते लक्षण अथवा गौणः अयं प्रयोगः। समीचीनम्। एवञ्च इदानीं यथा महद्भूतश्चन्द्रमाः इत्यत्र महच्छब्दः गौणः इति कृत्वा गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इति परिभाषां सञ्चारयित्वा आत्वं न भवति, तत्तत् कार्यं न भवति इति यथा भवद्भिरुक्तम्, एवमेव कृष्णः, श्रीः, ज्ञानं, द्रोणः, खारी, आढकम् इत्यादि शब्देभ्यः प्रथमा भवति द्रोणोव्रीहिः। यतः तत्र गौणमुख्यन्यायः न सञ्चरति, तत्र वर्तमानः अर्थः मुख्य एव। अतः तत्र प्रथमा सिद्ध्यति। द्रोणोव्रीहिः इत्यत्र तु प्रथमा नैव सिद्ध्यति। समीचीनम्। अयं द्रोणशब्दः गौणः। इदानीं पश्यन्तु, इयं प्रथमा विभक्ति। यथा आत्वं
मुख्ये एव प्रवृत्तं न तु गौणे एवमेव इयं प्रथमा विभक्तिरपि कुत्र प्रवर्तते मुख्ये एव प्रवर्तते न तु गौणे एवञ्च यत्र मुख्यार्थवाचकः शब्दः द्रोणः खारी आढकं वस्तुतः तदेव उदाहरणं भाष्यकारैः दत्तं भोः द्रोणः खारी अनावश्यकतया द्रोणो व्रीहिः इति प्रयोगम् आनीय तत्र बहुविचारः कृतः तत्र सूत्रार्थः परिणतः सर्वं जातं समीचीनम् इदानीं किमस्ति एते किं वदन्ति अयं शब्दः द्रोणः खारी आढकम् इतिवत् नास्ति द्रोणो व्रीहिः इत्यत्र अयं द्रोणशब्दः द्रोणपरिमिते लाक्षणिकः गौणः एवञ्च गौणः जातः इति कृत्वा अत्रापि प्रथमा विभक्तिः नैव भवति इति एतेषाम् आशयः गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः मुख्ये एव प्रथमा विभक्तिः भवति द्रोणः खारी आढकम् इत्यादौ गौणे इयं प्रथमा विभक्तिः न भवति द्रोणो व्रीहिः एवञ्च अत्र गौणे प्रथमा सिद्ध्यर्थं सूत्रे परिमाणग्रहणं समीचीनम् इति एतेषां पक्षः इति सम्यक् भावयन्तु अमुं न्यायम् एतां परिभाषां गौणमुख्यपरिभाषां गौणमुख्यन्यायं सम्यक् भावयन्तु इतोपि बहवः विशेषाः उच्यन्ते न्यायस्य उपरि इदानीं खण्डनं कथं क्रियते अत्र प्रथमा विभक्ति प्रवृत्ति विषये अयं न्यायः न प्रवर्तते इत्युच्यते तत्र आत्वविषये अयं न्यायः प्रवर्तते प्रथमा विभक्ति विषये तु अयं न्यायः न प्रवर्तते उच्यते किमर्थं तत्र न्यायः प्रवृत्तः अत्र कुतः न्यायः न प्रवृत्तः इति ज्ञातव्यम् अतः परिभाषायाः विषयः कः इति ज्ञातव्यं परिभाषायाः स्वरूपं किञ्चित् ज्ञातं चेत् उपरि गन्तुं शक्यते एतत् सर्वं मनसि स्थापयन्तु विचारं कुर्वन्तु चिन्तनं कुर्वन्तु एतस्य उपरि ये विशेषाः सन्ति तान् विशेषान् श्वः पठामः अत्र स्थापयामः स्वस्ति स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते